श्री वृंदावन बिहारी लाल की जय। श्री राघवेंद्र सरकार की जय। श्री हनुमान जी महाराज की जय। श्री गुरुदेव भगवान की जय। उमापति महादेव की जय। कृष्णाय वासुदेवाय देवकी नंदनाय च नंद गोप कुमाराय गोविंदाय नमो नमः। सदा सेव्या श्रीमद्भागवती कथा जस्याः श्रवणमात्रेण हरिचित्तं समाश्रये। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देव महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। अतुलित बलधाम महेम शैलाभदेहं दनुजवन कृशानुं ज्ञानिनामग्रगण्यं सकल गुण निधानं वानराणामधीशं रघुपति प्रिय भक्तं वातजातं नमामि। कर्पूर गौरं करुणावतारं संसार सारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। प्रेम से बोले आनंद कंद भगवान की जय। कनी आवाज के बौआ के आर सरस कर हल्का तो कनिए। श्रीमन नारायण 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 श्रीमन नारायण हे भजुमन नारायण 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 भजुमन नारायण रघुवर नारायण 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 रघुवर नारायण हे कृष्ण नारायण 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 कृष्ण नारायण गुरुवर नारायण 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 गुरुवर नारायण हे बद्री नारायण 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 बद्री नारायण श्रीमन नारायण नारायण। पुरुष भगवान की जय। श्री वेद पुरुष भगवान की जय। भागवत भगवान की जय। ईश्वरोऽप्यभवदभेक्षुर वामनो पितृभिक्रमै त्रिनलोकान् क्रान्तवानयो वै सकृष्णं कुरुतात् कृपाम्। राजोवाच स्वयं भवस्समेह जय गुरो वनसारं विस्तरात् श्रुतारं यत्र विसृजाम सर्गोजित समानं मधुसनां यत्र यत्र हरेर्जनमा करमान च मनीषां गृहन्तकव्यो ब्राह्मणातनुपदनुसृणतारं च स्मन्तस्वारं च महाब्राह्मणं स्वभावनं चतुर्मानं कर्तारं ते स्वानपदादिभवा। हरिशिर्वाच मनोस्मना गीताखरकल्पोरसंभवाधर्मादिशतो यत्र देवादीनं च सम्भवाकृत्यानदिभक्तं च धृतासुतयमनोरन्धमज्ञासृधानं भगवान् पुत्रतामगता कृतं भगवतान कपिलसान प्रणयतं आख्यातो भगवान् जगोचस्कारं कृत्वा विरक्तः कामभोगेषु सद्रूपापदे प्रभोर्मिश्रजराजमतपसोरं सौभार्ये च वनमां सदा स्वनन्दारामं वर्षदानं पदगेन भगवनसुरेण मतपापनार्थं च घोरमितपानं भारतमनुर्वाच जयन जय सिद्धेन विश्वं विश्वं जयते रमायमा यो जागृते शयान सुमानं च पदवे शयानं जातरसम्राण विश्वं मा जतकृत्यानां जगदा तेन देक्तेन भञ्जीतामा गृद्धमकसिदाधनं मा योजनस्य नपस्सन्दपचक्षरसानां रस्यतेनं जातं भूतनिर्यं देवां च सोपरनामपदापता दाजशानदेवधर्मागुरवान्द्रावहेरस्वानं च स्थानं च विश्वं च वचनतेन सुसकायवतं ईश्वरं सत्यानं संज्योतिर्गुणानं च धते सम्मतपानं सत्यानं च तां नित्यजोषानमलिमाथेन धागैर्सर्वतानं निहितवेन हिमानुप्रसारप्रधानप्रभतेन विश्वभगवान् सूत्रं विश्वतेन आत्मलाभेन करुणात्मन सन्देशते देवा तमेहमानमृहङ्गलं तपम्यासीरं च वणजानयोदितं मा परीक्षणादमनन्तं नानिज परमसंस्थं मा प्रभुं प्रपद्येऽखिलधर्मभावनमा। श्रीशुकवाच इति मन्त्रोपनिष्टं च मातसं दृष्ट्वा जातुधानस्वानिराशुतारं तासानं वृक्षाणं यज्ञसर्पतो हरीरं च जामे परिवृतो देति हृदानं च धामासुद्रविष्टपमा शरोजसोदित्यस्तोमानुरगजं सतो भवद्विस्मानं चरतेनं सुग्रासं जातपजानं तद्रजमानसेवसानं च धृतानं धृतानं सप्तानं सुब्रह्मवादिना शिरस्तातुस्तानामपद्यं हृतां तस्यामजज्ञे ततो देवो विभोरित्यादिभिः श्रुतः। अष्टाशीति सहस्राणि मणियोगे धृतानुध्वानतसेन युगमाधवनमचारणदृशायतमदामलवेदो वसिष्ठतनया सप्तादिशानं ब्रह्मदादेव नमसत्यादेवासुधाभद्रादेवान्द्रस्तु सतितानं धर्मसंस्कृतानं भगवान् अस्तनेन सत्यस्तेन यक्षादोरं जातः सत्प्रदेशः। शोनृतादप्रदोक्षिलमानं च ग्रास्यानं मधुरदानं च सतिवासकानं चतुर्जातभ्राणमणनां च तापसानं च पदभुडाधमकृतवान् च तत्सुतानं सतकानं योगीरानं रसामेश्वरा ज्योतिर्धामादं सप्तरसानदान्द्रेण देवान् सुमदानं रसवेनं जातर्वानष्टालदेवतेन मित्रदां सिन्धेसानं तदाभिषज्ञे भगवान् हरिणा हरिमेध समृत्यानमसीयं गौजिन्द्रो मसितो ग्रहात् विराजोवाच वादरायणमेतदवै स्तोत्रमिच्छामहे वयम्। हरिर्यथा गजपतिरं ग्राहस्तादमस्तानं सत्कृतासुकृतं पुण्यं धन्यं स्वस्थानं शुभं मातृसुखं भगवान् हरिः हरिं सुतवाच प्रकृतिवेन वादराजन प्रदर्शेन कथासु योजतो प्राप्य प्राण प्रतनतं राधभामनावसिरं सदसरं जासमस्रमतां श्रीमद्भागवते महापुराणे पारमहंसां संहितायाम् अष्टमस्कन्धेनं प्रथमोऽध्यायः। श्रीकृष्णार्पणमस्तु। श्रीशुकवाच आसीद आसीद गिरिपर्वतमानं तिरुश्रुतेनं च शीर्वदेनं प्रधानं श्रीमानदानं श्रुतेनं तापदावसं पर्यवन्दे विरदं नवतितं मालसमुडासीनं च रविसान्यादिवेन सुगणेव सर्वानं रत्नधातुविचर्चते नानातुर्मलता गुरमेघनिर्घोषे श्रां श्रुतेन तेनं समन्तात्मप्रभृतेन मकरदशामलं भोमरदाननादिभेनं च सिद्धचारणगन्धर्वे विद्याधरमौरगेन्द्रसुप्रवचनदानवन्दरा। यत्र यत्र संगीत सन्नादिवर्तमानगान मामया विरगन्ते सरियानं शालगनं संज्ञानं च नानारसादुर्लङ्घतेनं च चित्रधर्म श्रवणादं स्मारणाद् विग्रहं श्रुतानं साधिस्थानाद् च तस्रोण भगवतो पुरस्महावरुणस्महात्मना औद्यानमतेन नामानाम् आक्रीडं सुरयोषिताम्। सर्वतोऽलङ्कृतं दिव्यगणत्तं चापसकात्तुरेण मन्दारि पारिजाते से पाटलाकोशसम्भगेनं ज्योति प्रियालस्वानधनाथवीनं च गुरुसानधीनं च गुरुजोडमिरभूरगेनं च मदगे शालकाताले सदासुरनार्जुनं जगस्वानधीनं चक्रसुचन्देनं मापचवन्देनं गोविदायनं शरणे सुधारवे द्राक्षेक्षरं भादजम्बविरभद्रक्षाण श्यामलेन विलवेन गुरुदेशानं च बलगडाधवीनं च तस्मिन्द्रं सोलं जलसुकाञ्चन पङ्कजमा कुमदोदपलकङ्कजान सत्पत्र श्रियोर्जितं मामतघटपत्रदेश्चेरं सकन्देशमकलस्वरे हंसकारतमाकरणं चक्राकेशारसैरवे जलककृतेन जलतानं मामत्सागहृपदमरवनं जागतं भवेत् सर्मासुगुरुदें मा कुन्देकरबालस्कोजनं जागृशेन जाकोजेन शृणितारसमानगदादेवीनं च मल्लिकासपत्रे समादेवी जलकादेवी शोभितं शोभितं हृदयनं च स्थाननाथवीनं तत्रैकदारस्वानजासकरुजानजासर्वनं च साटकानं च ऋषकृतेनान्नपात्रं विशालमगलमं च प्राजनमनस्तेनं च वन्दनाथपात्रं गजेन्द्राग्राससानं ग्रगानं च वर्षालं जागतभ्रमन्दिरं सकरुकृतस्नानं सर्वदाश्रमया ब्रकापराः सर्वसानं सल्वानं गोपकृतानि राधकासानि च चन्द्रगृहेण सधर्मतृप्तं कपिर्भेरेण मदच्युतमानभेदृताः यदक्षजैवं वसर्मगतो गजो नमजधाबलं सोदबलो चक्रं साधनं गोरपनुसानं च बलविलेसानं चित्तबाणं गजानं स्वारदं चासकलं हृदयं सरोगतं च जगदन्तर्गतो भैरवतेन समासस्रोगं महिपतेन सहस्राणस्रोतं रतोगेन्द्रसमनयोजसां कालेन दर्घेन महानभूतसर्दानं रोतेन स्वानं समदलो समदराजं सारदं सारदं दातामिमे नामामि मे ज्ञातमातुरं गजानोगतभगरणमर्वन्दवे सुतमाग्राहेण वसुतमनाप्रतो नमकृतस्वारं जामतं राजरम्मानं चित्वानदन्तोगद्वर्चनद्वावतपरसमा वेतं प्रपण्डं प्रपातद्वारं मृत्योरं राधातं शरणं जातमीमहि। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धेनां द्वितीयोऽध्यायः श्रीकृष्णार्पणमस्तु। श्रीशुकोवाच एवमपि समाधाय मनोहृदे जाप परमं जाप्यं प्राग्जनमृषेन्द्रोन्द्रवाच ॐ नमो भगवते तस्मद्रितायकं वृषायाति बीजाय वृषायावधेमि स्मृतं च तस्येतं जीनीतं च इदं स्वयं जो अस्मात् परमास्तं प्रपदे स्वयं भवं च सोमात् निजमयाविदं क्वचित् विभातं कौश तत्र आभिदृक्साक्षो भयं तदीक्षते स आत्मोलोकतमां परात् परः कालेन पञ्चतमीतुष्पाले सर्वेषु तमस्तासति गहनं गम्भीरं मा यस्य तस्य पारि विराजितो प्रभो न सुते बालसंवितुर्दन्तः पुनः कोरति गन्तुमेरुतमा यथा यथा नरस्याग्रजे चोद्रत्यानुक्रमः समाभु द्विदिक्षभोजस्पदं सुमङ्गलः विमं सङ्घामुनः सुसाधवः सरन्तलोपने भूतात्मा भूता स्वहृदय दीनो विदितेजस्य जन्म कर्माणो नाम रूपे गुणदोषेव वा तथापि लोक संभवाय स्वमायातानुनिकालमिच्छति तस्मै नमः प्रेषाय ब्राह्मणे अनन्तशक्ते अरूपायोरूपाय नमः सजकर्मणे नमः आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरं हृदाय मनसचेतसामपि सत्येन प्रतिलभ्याय निष्कर्मस्थानः कैवलनाथाय निर्वाणसुख नमः शान्ताय घोराय मूढाय गुणधर्मणे निर्वेशाय साम्याय नमो ज्ञानघ्नाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वबाधाक्षमूल्या प्रकृते नमः सर्वं ते गुणदृष्टे सर्वप्रत्यये हेतवे सच्चिदाभासाय ते नमः नमो नमस्ते खिलकारणाय निष्कादनाद्भुतकारणाय सर्वागमामहरणवाय नमोपवर्गाय परायणाय गुणारचन जदस्मपाय तक्षोभविप्रसितमानसाय नैष्करण भावविवृतिकामा स्वयं प्रकाशाय नमस्करोमि मातृक प्रपन्न पाश विमोक्षणाय मुक्ताय भूरिकरुणाय नमो लयाय स्वांसेन सर्वधनो मृते प्रतीता प्रत्यग्दशे भगवते बृहते नमस्ते आत्मजात गृहपते सुशक्तिर्दुष्प्रापणाय गुणसंविवृताय मुक्तामभेश्वरदे परिभाविताय ज्ञानात्मने धर्मार्थकामा जन्धर्म कामात् विमुक्त कामा भजन्ति इष्टां कृतमा प्रवन्ति। किं करोति मे भद्रो विमोक्षणं मयैकान्तनसकञ्चनार्थं वाञ्छितं देवी भगवत्प्रपन्नाः अत्यद्भुतं तच्चरितसमङ्गलं गायन्तानन्दसमुद्रमगनातमक्षरं ब्रह्मपरं परिसमभ्यक्तमाध्यात्मिकयोग्यं मतीन्द्रं सूक्ष्मपातदूरमनन्तमादिं परिपूर्णमेजसब्रह्मादयो देवा वेदा लोकाः सराचरा नाम रूप विभेदेन फलव्याचा कलया गता यथार्थ सरोवरे समृतो सौन्दर्यान्त सयोजितः तथा यतोऽयं गुणसमप्रवाहो बुद्धिर्मनः खानि शरीर सर्गा सबै न देवा सर्वर्तितङ्गान् न पुमानुजन्तः नायं गुणः कर्म न सन्न चासं निषेधशेषो जहितादशेषा जे जीवसेनां यः मया किमन्तर्वस्ताडुभेन कालेन जसविलपदादलोकावरणः समोक्षं सोऽहं विस्तृतं विश्वं विश्वेश्वेश्वेशं विश्वात् मानजं ब्रह्म प्रणो परमं पदं योगरन्धित कर्माणो योग विभाविते योगिनोजं प्रवसन्ति योगेशं तुङ्गदोषं नमो नमस्तुभ्यवेदशक्तिद्राघृत प्रपन्न प्रपन्नपालाय तुरन्त शब्देकदिन्द्रयानामानपात वर्तमनेनायं वे सोमात्मानं तं द्रुत भगवन्तमदोऽस्म्यहं सुशोकवाच एवं गजेन्द्रमुपवर्णित ब्रह्मादयो विविधलिङ्गविदाभिमानानि तेजतोपससृखिलात्मवाता तत्राखिलामरमयो हरिरामिरासीत् तं तदर्धामफलजगन्निवासा स्तोत्रं निसन्दयः सन्दबुद्धि छन्दो वैरणकरणसमहीयमाना चक्रायुतो यतो गजेन्द्रः शोवन्तं सरसबलेन गृहेतातो दृष्ट्वा कृतमजङ्गहङ्गुवाचक्रम् उत्क्षिप्य साम्बुजकरं गृहमाह पृच्छा नारायण खिल गुरो भगवन् नमस्ते। तं वीक्ष्प्रीतमजः सहसावतर्या सग्राहमासु सरसः कृपोज्यहार ग्राहादिविपाटितमुखादरणं संपश्यतं हरिरममोचोदिस्त्रियाणां श्रीमद्भागवते महापुराणे पारमहंसां संहितायाम् अष्टम स्कन्धे नाम तृतीयोऽध्यायः। श्रीकृष्णार्पणमस्तु। श्रीशुकुवाच तदा देवर्षि गन्धर्वा ब्रह्मेशान पुरोगमां ममचोग्रसमकागारं ससन्तं करमत्तद्धरे नेतरदन्दो भयो दिव्या गन्धर्वानर्तोर्जगो यस्याचारणा सिद्धतिष्ठानं पुरुषोत्तमं योऽसौ ग्राहसवे सत्यं बलमामिस्वरूपधृगा मुक्तो देवलसापेन होरगन्धरसत्तमा। श्री शुकुवाच तदा देवर्षि गन्धर्वा ब्रह्मेशान पुरोगमामवचुकसमासारं सौसन्तमकरमत्तद्धरे नेतर्दन्दो भयो दिव्या गन्धर्वानतो जगोर्वस्याचारणा सिद्ध्यातुष्टभो पुरुषोत्तममा जोसोग्रासवे सत्यं परमासुररूपधृकामुक्तो देवलसापेन होरुगन्धरसत्तमा प्रणम्य शिरसाधीतानुक्तो नमरूपबिम्बा आयताजिसोधामा कृतन्यानुगसत्कथामा सोनोकम्पितमीशोरं परिक्रम्यं प्रणम्यतं मम लोकस्य पश्यतो लोकं सदगवानमुग्धगरवसः गजेन्द्रो भगवान् स्प्रसादभक्तो ज्ञानात् बन्धनात् प्राप्तो भगवतो रूपं पीतवासा चतुर्भुजा सौवे प्रभवतो राजा पाण्डवो सप्तमा इन्द्रदमरमतिख्यातो विष्णुव्रतपरायणा स एकदा देहात् भवान् गृहीतमाद्रिपतेन हरिं जटाधर सतापसनं तापोच्युतं मासवर्चयामासुकुलालचाश्रमः यदक्षातमहायसामणि परिस्रुतं नाभिक्षं समार्दान्नादिकं मा रहस्योपाधृतगोपः तस्मायां सा परमान साधोरम्यमाद्वाद्रमादयस्सा प्रपापबन्धावसतां तपान्धमगजः यथा गजः स्तवमते सैव। श्रीशुकुवाच। श्रीशुकवाच एवं सप्तावृतस्थानं भगवान् रसानगानं गोपिणमलसेनं चातुर्धारेणावद्रमकौमारजसुधारयातपासनमा अरमश्रमानुभावेरद्वानस्वेनमेवं युक्ता गन्धर्वसिद्ध्यापवधेर्विगीयमाना करमादपतं सवपनं च करुणार्सनोगात् एतन महाराज तवलितो मया कृष्णानुभावो गजराजमोक्षनम स्वर्गं च सस्समकलमापसमापहं दशप्राणामकलपरिधरणपदानमिधानकृतर्षकामादिजातयः सचम्रात्रत्थाय दशप्राणानुसान्त्यतमा हरिप्रेतो गोजेन्द्रमुकृतसत्तमः शरणवतां सर्वभूतानां तद्भूतात्मया भो श्री भगवान् वाचा जीवन्तं सर्वते जयं कृतन्तरं कारणं वेत्रकी चक्रे नमनामकलवानं सर्वाद्यानं परमनमनस्वचारं श्रुतमे प्रियमधामसे दीपं जवासरमा श्रीवत्समकवसमं बालमकलमकमद्वारकमासूत्रपाञ्चजनं चासूपर्णमदकेश्वरं मासे समकलपरं सस्मानं श्रमदेवीं मदाश्रमा ब्राह्मणं ब्राह्मणं नारदृशं च ब्रह्मणादिवीरसमस्कृतेन श्रेण शोभमदाश्रमं च दाक्षायणी धर्मपत्नी सोमकस्यापयोपयोपरि गङ्गां गङ्गा सरस्वतीमनन्दं न कालिन्दे सद्मारणं माधरमं स्मार्शानं चापनलोका समानवान् तत्तमापरुणात्रिं देवडेदं सौसमायतास्वदेवं रूपाणि मिच्छन्ते सर्वडिगिलात् जेमस्वन्दिदेगानं प्रतिपद्यं ददातेरं च तेषां प्राणत्येजाहं ददामि विलमं पतिं श्रीशोकवाचत्यासुकेश प्रणध्यानं जलतमोतमं मार्सवन्द्यासमरारोहं च खगादिवमा श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे नाम चतुर्थोऽध्यायः। श्रीकृष्णार्पणमस्तु। श्रीशुकवाच राजनवेदनं ते हरे कर्मानुकासरं राजेन्द्रोगणेन्द्रोक्षरमन्यमरेवतमदन्तरं शरणपञ्चमो रेवतो नामामस्तादसोदरा बलिविद्वांसपाशानं सुतार्जुनपर्वकारं सुन्दरं सुरगणानं च राजनभोजनराजनं धर्मेरोमापेदशीरार्तभासरोतिजा पत्नी वैकुण्ठासु प्रसारं वैकुण्ठे सरस्वतेन देवसकलाचके वैकुण्ठ भगवान् स्वयं वैकुण्ठमखिलदोजेन लोकालोकनमस्कृता रम्या प्रातमानेन दिव्या तत्प्रियात् कामया तस्यानुभावाकृतवरं गुणासवरमोदयानं भगवान् स्वेन सुनाडिकरोगुणान् हस्तचक्षुकं महाभद्रस्याचक्षुमानमयमनः पुरोपुरसुरदिपिनिसाननादपादमिन्द्रसानं देवाप्रासनयोगनां समर्पे राजर्तमाननाथगदान्तत्रावति सम्भूतानं च वीराश्रयां सुधाः अजितो नाम भगवानासीरं जगदहवदेन च शूरानं साधिता सुधा ब्रह्मसन्निधिं तथा कर्मरूपेण मन्त्रा राजोवाच। राजोवाच यथा भगवतावतसेनं च शिरसागरं तस्थानं च तथा समाननानं यथामृतं श्रीप्रातस्मानुभूतदानं यत् भगवतः कर्म वदस्व परमादवतं मातुर्द्वारेण साधुतं तेन द्वारं च सुतं च सूचिरं च तापतापितमा। सुतवाच संपृष्टो भगवानेवनं द्वैपानस्ततोद्यानं प्रबन्धिनं च हरिप्रजानं प्रजगर्मे सुखवाच यथा चतुर्देवानं बाधमानं सदादीनं कदासो निर्दानं च भूयसानं जिताग्रवासं सापादं चन्द्रालोकास्त्रियो निर्पा नेसर्गपानेत्रैनं च निरसपार्यादक्रियाणं संहितं सृगनामं महेन्द्रवरुणादयानं च नादिगच्छन्तवन्तं देवनाकृतो निपुनसनं मागतो परमसभां जगदस्वानं च सर्वसानं सर्वविधा च जगदनं प्रणतां परमेष्ठिने तां स विलोकितपारसानं लोकान् सर्वविलासानं धारो समितेनं सानं सर्वधेनं च परमा ओवाच बलवतो नमदेवान् स भगवान् परे नमः। अहं भवोचतेन ग्रन्थानमसादपतिं ददाजं च शावतारस्मानवतेन प्रधानं सर्वे शरणं तव ब्रह्म नजस्य मध्यो न च रक्षणीयो नोपेक्षणादरणं दिक्पक्षः अथापि सर्गस्थितानि नारदं गते रजस्तामजांसि काले अयं जतस्तमतिबालनदक्षां सतं जसानं भवायदेन तस्मात् प्रजां शरणं जगदगरमस्सानमनोधासुतसंसुरप्रियः। श्रीशुकवाच इत्याहासरेन्द्रेण वेदासतमेनतं माताधर्मतं साक्षाजगानन्दं सपरमाद्रासमुद्रतुकुलमदां प्रभुनं सर्वदारं ब्रह्मवाच अविक्रमं चासितमनन्तमाद्यानं गुहासं सकलान् नमामहे देववरं वरेण्यं विपश्यतं प्रणतोऽस्वात्मातनान्तरस्वारान्तपरमाछायातपोजत्रमुदक्षरान्तमक्षरमुखं दीर्घं च प्रजामहे अजस्य च कर्मजमाननानं मनोमयं मदानमासोद्रणा विविध्वसमासने बीजे यदक्षमाहस्तप्रदं प्रपद्ये जयैकपर्णं तमसः परं तद्वयं बलोकस्मानन्तमानम् असङ्गजमानदन्त महितमेनं मासतो जोगरथेन धीरानजकक्षार्थपसमायं जतो जनो महितमेदनार्धं नादृशमानं सुकरं वरे समनमाम भूतेषु समं चरन्तम् इमे वयं हृदयेन तन्मासतेन शिष्टाभेरान्तराभिगतं सूक्ष्मापभस्सवितमहे कृतो सुराजानमतप्रधानापादो महीयं सकदेवजस्या चक्षरभूतसरगमसरे महाप्रतिमातपततं प्रसीदितं ब्रह्म महाविभूति अम्भस्तजत्रेतुदारविरयं सिद्धन्त जीवनवर्धमाना लोकाश्रयोतघनलोकमाना प्रसीदता मम महाविभूति सोमं मनोज समामरन्ति दिवोकसाम्बे बलवन्ध्यासो ईशो नकानां व्रजनं प्रजानां प्रसीदतं स न महाविभूति अगणितमकं च जातवेदा जातत्वानुमानं तस्मानुसातपसितं सा महाविभूति। महाविभूति श्रीवक्ष श्रीवक्षसारद्वासनिजासीनं धर्मसुरेशानं सुभूतेनं दृशानरामविहारादृशं महाविभूति विप्रभवं ब्रह्मचदसमजगह्यं राजनयाचितवधबलं जातध्वानचान्द्रतत्रोपसितं सा महाविभूति लोहोधरात् प्रदर्शानज्योतिनस्तम्भसभ्यं स्वेरकामा भ्रमोमयं वक्षं भवस्तु काल प्रसीदतां नः सा महाविभूति द्रव्यमकर्मकर्म गुणान् विशेषं यद्योगमायापितान् पतन्ति चतुर्विपाप्यं प्रणापवापपदं प्रसीदतां सा महाविभूति नमोऽस्तु तस्मापसन्तसक्तये सराजलाभवर्धमानमनमस्ते गुणेश माया रजते समृत्तविरणा सज्जमानां भवस्तदूते सत्तमनवदर्शयानासुरानुगोचरं प्रपन्नपानां प्रपन्नानां दक्षमानं सम्मतं ते मुखाम्बुजं मा ते स्मार्दे रूपे काले काले स्वयं बभौ कर्मं सुपर्णजन्यो भगवान् साधकरोति क्लेशभोगलकाराणि कर्माणि विफलानि वानं देहिनं वृत्तानां तदिवाचृतवं त्वयि नमः नाभमः कर्मकल्पो बीपकल्पे संजानपदा कल्पो वृषस्यैवात्मानं दयितो यतः यथा हि स्कन्धसाकाराम् तरोरमूलावसेचनं देवमाराधनं विष्टो सर्वेषामात्मनः हि नमस्तुभ्यं मनन्ताय तिरक्तमर्थकर्मणे निर्गुणाय गुणेशाय सत्त्वस्थाय च साम्प्रतं श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां अष्टमस्कन्धे नाम पञ्चमोऽध्यायः। श्रीकृष्णार्पणमस्तु। श्रीशुकवाच। संतोष संतोष रे हम संतोष हम राजू राजा संतोष कहीं ना हॉर्न उहर नहीं लागल सब जाके गाछी में लगा देलकै अहाँके सब व्याकुलता रहै छै लोकके सुनैमे की घरोमे सगरे जाइ छै अहाँके तखन परसराबो हम गेल रहियै तऽ कहलकै हमरा लग खूब आबैए आब अहाँ केओ कहियो नहि आबैए केओ कहियो आबैए तऽ आबैए की करबै ओ परसरा पर जो कोन पर घर छै लीला अहाँके अहाँ कहलियै आबैए आबै दियौ हुनका कहै छै आबै छै कोनो कोनो की होइ छै जे एकटा आबै छै एकटा बंद भए जाइ छै से कहलियै एकदम से आवाज किया नहि रहै छै कम बेसी सब भगवान के मालिक हाँ सएह सब बच्चा हमरे भगवती। कहाँ अटकै छै? अनधुन भऽ तुरत आबैके आबैके ओकरा ने बड़ पेट छै। भगवानके कम्प्लेन ठीके छै। एनाहिते आक्रमण भेलै। नीक बात छी। ओहिमे देखा भैया भागल छियै। आब हम से की करबै? हम लेबै आकाश हारबै पता अस्थिर से चलबै तऽ हमरा कोना ठीक राम जकाँ अहाँके ठुमुक ठुमुक चलैए। अहाँ हमर डेगे छै 2 डेगमे पहुँचबै, ओ हम की करबै? हँ हँ पंडित कथा करै छै। ताहि दुआरे मामी नींद होइ छै। राति 3 बजे देखलक आ राति 9 देखलक। टंकी मारि देलक 2 बजे। राधे राधे। श्री शुकवाच एवं मस्तसहस्रगणधानं भगवान् हरिर्सरन्ति सामृतेनं च राजचन्द्रकुलेतेनं चातेन सन्नहसा सर्वे देवान् प्रदक्षिणा नामशन्तवज्रतेनं नामगतो भगवान् भगवान् दृष्टा सर्वेण दानधर्मान् स्वक्षामृतश्यामानं लास्टमे अहाँके हमर अहाँ सबके परिचय दए देबै। हमरा सबके भए जेतै हमर घर एतऽ यऽ, हमर ई यऽ, हमर कॉन्टैक्ट नम्बर ई यऽ, ओहिमे अहाँ बाजि देबै, ओहिमे बुझि जेबै। कहऽ नहि पड़ल, लिखऽ नहि पड़ल। लास्टमे ठीक छै। थोड़ा दूर भाषा झुको। राधे राधे। ओन्ने मोड़ पर अबै बजट बजट। बनतै अहाँके जानवर जंगल पूरा पूरा संसार देखतै अहाँके। अहीँके अहूँ देखबै तऽ नम्बर छै पूरा संसार देखतै। पूरा संसार जतेक विश्वमे सब देखतै। भगवान मिश्राके सब देखतै। अहाँके देश रहतै तखन ने छै। दिल्ली अहाँके मैथिली सेवा समिति जेतै कि कतऽ नहि जेतै? ओ तऽ अहाँके बड़का चीज छी। अहाँके बैसले बैसले अमेरिका पहुँचल, बैसले बैसले अहाँके रामदेव बाबा की अहाँके पूरा संसार घुमल, फेमस हो गेलै एहि मार्फत घुमलै अहाँके। ताहि दुआरे मुँह कान नीक रहितियै बढ़िआँ। राधे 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 राधे। ब्रह्मोवाच नमस्ते गुणाय निर्वाणं सुखारुणवाय अरारस्वानं सुधाम्य नाम्ने महानुभाय नमो नमस्ते। रूपं तवैतत्प्रसादभेजं श्रुतभार्यान्वन्तरेणाजोयेन धातुं स्वर्गालोकाण्डशाभां सविश्वमर्ते तमज्ञासिमतमासीतदन्तमासादबन्धमन्त्रे तमादरन्तो जगतोदमध्यं गतस्य मृतोनं वरः परस्मात् तममामया स्पानं जवेदमुनिरमाय विश्वं तदनु प्रविष्टः पश्यन्त जगता मनसा मनीषनो गणरग्ध्वानुग्रहोपवस्थिताजधामि यथाग्निमेधस्मृतं च कोशो भवर्णपादो मने च मृत्युं योगैर्मनस्साधयन्ति हि त्वां गणेशबद्ध्या कवयो वदन्ति तम त्वामभयमनाथ समज्जहारं सरोजनाभासरोशनार्थं दृष्ट्वागतानुबन्ध सर्वे गजातभरतमेव सत्त्वं गतस्तात् खिलोकपालाभयं वधस्तात् पादमूलं समागतस्ते बहिरन्तरात्मनं किं वान् विज्ञानमशेषसाक्षिणः। अहमगिरिसंसरादयो वेदक्षाधनरिरङ्गेतवस्ति किं वा वदामि स्मृतगमवामिदस्तसन्नौरमदिदीर्यमन्त्रम्। श्रीशुकवाच एवं विरञ्चित्वाभिमातवे संविगायते समृतं तदेव जगादेवृतमानरानगिरानमध्वानरस्वानदानगावमेषे विश्रुताननकरश्रीश्वरा विहर्तकामासतारं श्रीभगवानुवाच। हन्तं ब्रह्मणो सम्भोहे देवामविभासितं सर्वस्महिता सर्वे श्रेयो वश्यानिदापुरा जातते दानवेस्तद्वातानां सन्धर्य विधीयताम्। कालेनानगृहीतयावद्भुवनं भवयात्मना हर्योऽपि सन्धेया सती कायार्धगौरवा अहीमूसकपददेवार्तश्च पदविङ्गते अमृतोत्पादने यतना क्रियता विलम्बितमा। जस्सपीतसवेदन्तरमृत्योग्रस्तमरो भवेत् छत्पाचरतरौ सर्वां मृत्युलप्सलौषधि बन्धारमन्दरमकृत्वा नेतं कृत्वा तु वासकं मा साहाय्येन मया देव्या निरमन्थानवदन्धृता क्लेशभाजो भविष्यन्ति दैत्यायोऽयं फलग्रहायोऽयं तद्मनोहजद्वारं यक्षन्तानसुरासुरा सङ्गरवेन सिद्धन्ति सर्वे दासां त्वया यथा न भवेतमकालकोटादविषादम्बपातमलो भवकारुणजातो रसमकामासवस्विनं श्रीशोकवाचारिदेवसानुमादिश भगवान् वरसोत्तमा ते समन्तरधिरासपानवासीरं दृष्टासरान् स्वानिरायकानुसुवेन्द्रितानमसलोकद्वानिनामकालप्रसृतानसृजोतपैरमश्रिया प्रमया चुष्टानाचिदासे महेन्द्रः महेन्द्रः सलक्षणा वाचा साम्बजित्पाद महामतिरसभावसन्तं सर्वं शब्दमरसोदममातद्रोजं देशचन्द्रसदालपानासमृतनिश्चेनं चाचेतं त्रिपुरवासिना ततो देवासुरा कृत्वा सर्वेदं कृतसौहृदानमुत्तमं परमं वार्धानं च परमं तप तदस्ते मन्दरगिरे त्वमौजस्मातं गुरुमदावदन्तं मन्दवीनन्यो शक्ता परिगमाहव दूरभारतसान्तारं सकृस्वान् यादया पारयन्तं गौरं च व्यवसानं विजयोपदे विजयो श्रीमद्भागवते महापुराणे पारमहंसां संहितायां अष्टम स्कन्धे प्रथमधरे मन्दिराचरणाय नमः नाम षष्ठोऽध्यायः। श्रीकृष्णार्पणमस्तु। श्रीशुकवाच तेनागराज मामन्त्रं फलभागेन वासुकं गिरो तस्मेनं नेत्रमवधं चामेधान् पिता अभे आर्यभिरे संधानं समृद्धानं जागृद्वारं रसप्रदानं वीरस्थानं ततो भवान् मृदेनं च महापुरुषेषतमा नागृहे मो वयं वक्षामहे मङ्गलमङ्गलम्। स्वाध्याय श्रुतसम्पन्ना प्रख्याता जन्म कर्मभिः इति तस्मिन् च पक्षं जग्राधां भगवद्भानस्थानं च एकमकस्वनन्दनानं धर्ममायातामृतानं च पयोनिदेवा मध्यमारणरे सुतानरोधमानोपेगस्वानब्रह्मवानन्दायसवानसनबलहन्मकसिरन्मासनवर्षेण च देवेनाधिपरेयसा बीलोकप्रदेशीनं च तत्रेषु महत्प्रसतोऽयं च तमत्यतं विक्षकुलाचलं पुनं समत्यदाग्रमन्दनं सुरासुरा दधार पृष्ठेन सदक्षयोजनं प्रस्तरणादेवी परो महाना सुरासुरेन्द्र भजवतोपवेपितं परे प्रपन्तं करजनं पृष्ठता बिभ्रतं तदा वरदरसमारक्षपो मेनेऽङ्गगण्डोजनं प्रमेयः तथा तथा सुरानुस्तेन स्तेन रूपेण ते समृतब्रह्मदेवेन मदवे स्वानदानविष्णुदेवेन नागदप्रबोधरूपा अपगन्धगन्धवस्वानिमान्याकर्महस्तेन सहस्रबाहो दसो दिवेन स्वान्योखेन सर्वपटुतिष्ठ उपाध्यमातमनिगोत्रनेत्रयो परेण ते प्रविशदा समेधिताः वामन्तरन्धिमदरसामदोत्करा महातृणां शोभितं चक्रमः अहिन्द्र अहिन्द्र भवो समद्रसायान भावरण बाधुदास पिटाधिपदास कृतवर्षमणजान तिमी दीपग्राह तिमी मंगलाकुलात् देव देव महादेव भूतात्मनं भूतभावना त्राहिना शरणात्पन्नां त्रैलोक्यदहनाद्विषात् त्वमेका सर्वजगदानं तं ब्रह्मा परमं गुह्यं सदस्मादस्मावना नानाशक्तिभिराभातसमासानं जगदीश्वरा तव शब्दयोनिर्जगदाद्विरात्मा प्राणेन्द्रियाणां स्वभाव कालः कृतं सत्यमृतं च धरं दद्यक्षरं यतं त्रिप्रदामनन्ति अग्निर्वखमते हृदेवतात्माचितमिदोलागवाङ्गपङ्गजमकालमगतिं तदखिलेखत्मनात्मना दिदस्कर्णोरसनमजले स्वयं मा नाभि नमस्ते सदन्नमस्त्वां शरीरसचक्षं जलस्मरेतं बराबरस्ताश्रयं तवात्मा सोमोऽग्नोर्भवाञ्जलिस्ते कक्षे समुद्राग्र्यो सजङ्घारोमाणि सर्वौषधगोधरस्ते छन्दांसरक्षासाप्तधातवा स्त्रियमया त्वं मृदस्य सर्वधर्मा भगवान् पञ्चोपणस्तवे षड्ध्वानधरन्धरभर्गा यतं मृदवासं परमार्थतत्त्वं वेदं सजं ज्योतिर्वानिर्भवस्ते छाया तदर्मे सप्तैर्मदध्यानपदार्गासृतानदेवाछन्दवैर्संसम्राणा नातिकृत्वादिलोकपालस्वानवाद्यं ज्योतिर्वरदजानदस्तमसत्तमरजतपरमदरस्तभेदवा कामा जे राम गुरुहृदयनं चिन्तया दुरङ्गीतं चरन्तमभया तपसा विसप्तं कथं तवोग्रपुरुषं नृसन्तं निरतं समना श्मशाने तेनो नमो ते पदंस्तवं हातलज्जा। झुकै जाए श्री सुकुवाच पीते गरीबसाङ्कृतवानदानवानस्वान्तरसासन्तहृदां ततो भवता तामग्निहोत्रिमसोरिवान् ब्रह्मवादिना चक्षुषदेव्यानुसमेधाय सेन्द्रवानो चेन्द्रवानावधानवानरमसनबलप्रसां चक्रेन्द्रश्रक्षया तदैरावतो नामावारणदविरगदं विस्मृतेदृशाननादहमस्तप्रणं महोदसवान् सर्वाचक्रस्वानरात्मनं सर्वलोकरवसनमा विलोकयन्ति विलोकयन्ते निरवृत्तिमात्मनं पदम परम चा विविरासमाधुकरम गन्धर्वयक्षा सुरक्षसिद्धचारणा त्रिविष्टपा त्रिविष्टवेयादसोनापिबन्धदः नौनमतभोजस्रवानरजनो ज्ञानमखिद्रवानसर्वधर्मा सन्ध्यासपादमकामनिर्जय स्वायश्वर किम्बरितोपवाश्रय धर्मः गजतमनमात्सोर्धम्मा त्यागमकदशरथमाधवसंसमत्यगारणमा व्यर्जनसमार्यादिकृतम्मानाहितयोगनसंविवर्जिताः यत्रो वयमकुत्रसु मङ्गलमसुमङ्गलमकुतस्वानदेहिमानमेवं निर्स्वादङ्गवेनं च परमदृभाग्रमरायणं च ब्रवे परं सर्वगुणैर्रक्षितं रमामकन्तं निरपेक्ष विप्सतं मातस्यां सदेशोऽसुतिं नवकञ्चमालां मागन्धमधोमृतपरोधगिरोपश्रेष्ठा तस्थो निधाय निगडे तदरो स्वधामा संप्रीतः सा विकसन्नजेन जाता तस्यास्त्रजोरमजनकोजनन्या जनको जनन्या शिवानं रमं लोक्ष्मीनं नेत्रसानं सात्रजलोकानं सकृतवानवादनमृतसनं देवानुगानं सर्वान् च गायतानं भूतमर्स्वानुरोचवे श्रियाविलोकदां देवासु प्रजा शीलादिगुणसम्पन्नानमदेवेन नित्योगानं कदत्रपानं यदा च विक्षताय लक्ष्माणं चापभर्देवदानवा अदाशितवारणं देवी कान्या कमललोचना श्रीधरसनं च हरिसमनमतेन मेनं च त्रिसवारणं च अधिष्ठन् उदतिष्ठन महाराजा भरसां च प्रमादवदां त्रिस्मानदेनं च कम्बकस्मानकेशनं च श्यामतरुणं सर्वेण सर्वाभरणभूषणं वीतभासां चतुर्मान्तके शान्तं सुखं संवेकरं च अमृता पूर्णकलशं विप्रथं सुविभूषितं मा स्वामे भगवतं साक्षात् विष्णुं स्वान सम्भवः धन्वन्तरीति ख्यातः धन्वन्तरीति ख्यातम् आयुर्वेदसमण्डलभाकान्तमालोक्यं सरासर्वे कलशं साम्प्रदामृतं मा लिपसबन्धं सर्वस्तूनेन कलशं प्रदर्शाहरमणिमार्स्वान्तरात्मजेन हरि शरणमामयोरं तदमिलमाघोरं भगवान् मा सिद्धनप्रदोरवरं साधित्स्य मामया यतः कलिर्भूतिसारं ददते तदचेतसमहं परमहं परमं न त्वं हि त्वमिति प्रभो देवाः सम्भागमर्हन्ति ये तुल्याया सुधेतवा सत्रयागरस्तेनं स धर्मं सनातनमः इति सुमन्त्रेणमादेति याजातमत्सराणं चतुर्वा प्रबलान् राजन् गृहीतकलसानमहो एतस्मिन् विष्णो सर्वोपायादिपतिसुरा जोसोदनं देशानं च दधार परमाद्भुतमा प्रोक्षणयोधबलस्यामान सर्वाण सुन्दरं मा समानकरुणाभारं सुगणमान नाम नवयौवनप्रस्वानकुसोदं मा मुखामोदानुरक्ताङ्काराविलोचनं मा बिभ्रतद्वारेणं च मालामग्रवालिकां सुग्रीवकण्ठाभरणं मां संगतवादभूषितं मा वृषभानं धूपोसारमकाञ्चार्ध्वानिधानरोपणं मा संप्रीतस्मृतविचक्षारध्वानलोकनेनं मा देतयो धवचेतसो काममुद्दीपयन्मुः श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां अष्टमस्कन्धे नाम अष्टमोऽध्यायः श्रीकृष्णार्पणमस्तु। श्रीशुकुवाच ते अन्योन्यतो सुरापात्रं हत्यादा त्यक्तसौहृदा शपन्तो नस्तमाधर्माणामायन्ते ददृशस्त्रियमा अहोरोपमहो धामहो शमनमं वयानते स्मृत्वा स्मृशान जातया तव कान्तबलाक्षीरं कुरुरञ्जगरससे कस्यासि वदवामहोरवदन्ति मोनां शराणावयं जातवदेनं च शितगन्धर्वचारुरेणां सकोजानीमो लोके सकतो निर्हीनात्वं विधनासु प्रवरं प्रीति दासे शरीरनाम सर्वेन्द्रियाणां प्रीतोऽपि धातं सुकृतेन किमा शातं नः स्पर्धमानानां ज्ञातिनं मतभेदानं दहसानं सोमद्वीपयमगवास्वादानं भ्रातृमकलसपोरसानविदस्थानधान्यानमने विभेदो यथा भवेत्। यतममन्त्रधौरं देवस्वानजातहरिवटसानं श्रीभगवान् वाचा कथमकसमाजयादवनमस्वानमृते शालाप्रितां स्त्रीणां स्वैरिणीनां ततो ततो गृहीत्वामृतभाजनं हरिप्रसादरामगेयां प्रध्वानं च साधुसाधवां कृतमया वृदेन च साधूनिमाम् इत्य। दत्त्वा दत्ता गोपि प्रभूते तस्यां नरेन्द्र करभार सकुलां श्रोणीतटागलसते रमादवदेः साकोजते कनकनपुरसङ्गितेन कुम्भस्तने कलशापानिरथा विवेश तां श्रीसदिनकनककुम्बलचारुकरणं नासावलोकवदनं वरदेवताक्षां संविच्छ संमुहूर्तवीक्षणेनं देवासुरासुरापट्टिकानाम् असुराणां सुधानां सपर्णामिव दुर्लभं मत्पाजातसङ्गानं नत्वां कल्प कल्पजित्वादप्रतपदवेनं चाजगतविदतानुद्रसोदरं जरामृत्योहरां सुधां देवालन्दसदां सकृतं कृपा तुष्णे महासंगते सेनं जागृत बाणयाजदानं संकृतं प्राणं जापर प्राणं प्रगात्राबाहुमान जावधानो प्रियं मादिप्रधान वृक्षाणां सर्वानन्दर संगतेन प्रसारदुरसेनं चक्रेण च चक्रेण शूलधारेण चक्रेण शूलधारेण जहार प्रदास्तेन देशनं मौदेशं च सुधा दोषतार्तारण्यतोचवर्षमानवेदं च जस्तपरप्रजन्द्राग्रजां देवेरदे इदप्रायेमृते देवे गन्धर्वलोकभावनाः तस्य तां सुरेन्द्राणां शृङ्गरूपं जगृहे हरे एवं सुरासुरगणा समदेशकाल हे तत्त्वकरणगतमतयोऽपि फले विकल्पा तत्रामृतं सुरगणा फलमञ्जदासपोमा जत्पादपङ्कजरजं शृण्णानदेत्या जदजोजते तशुभकर्म मनोवचोभिर्देहात्मजादसो निवृत्तदस्पृथक्त्वात् तैरेव सद्भवति यत्क्रियते पृथक्त्वात् सर्वस्य तद्भवति मूलनिषेचनं यथा। श्रीमद्भागवते महापुराणे पारमहंसां संहितायां अष्टमस्कन्धे प्रथमधिरेणां नवमोऽध्यायः। श्रीकृष्णार्पणमस्तु। श्रीशुक उवाच। नींद टूटे वाला दवाई कहा। अच्छा कहै छी। हाँ। अच्छा व्यवहारिक कथा एकटा कहै छी। हम तऽ पारायण द्वारा किछु नहि बीचमे कहऽ चाहै छी। आब हिनका मोन लागल छनि तऽ कहि दै छियै, हिनके पर घटा दै छियै। एकटा हिनके सनक व्यक्ति रहै, एहने रहथिन फरहर। संजोगसँ जहिना अहाँके किचन आ बरंडा एके अइ, तहिना हुनको किचन आ बरंडा जे दरवाजा तकर फासला देवाल एकेटा रहै। तऽ किचनमे साउस पुतोहु आ बेटी जेना अहाँ सब एखन रहै छियै, एहिना तीनू गोटे रसोई करैत रहथिन। आ बूढ़ा आ बेटा दुनू गोटे बरंडा पर बैस कऽ पेपर पढ़ैत रहथिन। तऽ संजोग एहन भेल एक दिन जे बूढ़ीके हाथसँ एकटा शीशाके गिलास फुटि गेलै। बूढ़ा बड़ पिनका बड़ ओगता तुरंत बेटा के कहलकै, देखियो तो जाके किचन में के फोड़लक गिलास। बेटा किछु नहि बाजल, बेटा बड़ सज्जन रहे। कहलखिन जँ बुझथिन तऽ बाबू आर हल्ला करथिन। बेटा उठा देलकै। फेर कहलखिन अहाँ हमर गप सुनलियै नहि, जाउ ने देखियौ ने। कहलखिन बाबूजी एहिठाम से बैसल बैसल कहि दी जे के फोड़लकै ये गिलास। कहलखिन के? कहलखिन हमर माय फोड़लकै ये। बूढ़ा डर से फेर पेपर पढ़ऽ लगला। कहलखिन तेहन हाकिम के नाम कहलक जे हमहूँ नहि बाजि सकै छी ओतऽ। लेकिन बूढ़ा के बड़ी आश्चर्य लगलै। कहलकै हमर बेटा छी, एकर अनुभव हमरा से बहुत बेसी बुझना जा रहल है जे हमहूँ एतै बैसल छी, इहो एतै बैसल छै, तऽ बुझलकै कोना कि एकर माइये फोड़लकै गिलास। बूढ़ा कहलखिन बौआ लेकिन अहाँ एतऽसँ कोना बुझि गेलियै? कहलखिन किछु देर पहिले हम गेल छलियै रसोई घरमे। कहलखिन लेकिन किछु देर पहिले गेल रहियै और गिलास एखन फुटलै है। कहलखिन नहि, हम देखने रहियै जे 3 गोटे मे छै के, आ तऽ हमर माय, हमर पत्नी, हमर बहिन। तऽ कहलखिन लेकिन एतै से बैसल बैसल बुझि गेलै जे अहाँके माइये फोड़लै। तऽ कहलखिन हँ, तकर कारण हम जनै छी। कहलखिन से कोना? कहलखिन यदि हमरा पत्नी बुते गिलास फूटल रहितै तऽ हमर माय कोन मंत्र पढ़ितै से सुनि लियौ। ई जहिया से हमरा घर आयल एकरा माय बाप किछु नहि सिखेलकै, एकटा सामान के एक ठाम नहि रहऽ देलकै, सबटा नाश कए देलक। कहलकै हमरा कनिया बेरक मंत्र हेतै हमर मायके, से मंत्र तऽ नहि सुनलियै। कहलखिन से नहि सुनलियै। आ कहलखिन यदि हमर बहिन बेते फुटतै तऽ हमर माय कोन मंत्र पढ़ितै से सुनियौ। बुच्ची किया तू काना लगले, क्या मन छोट भऽ गेल? काल्हि बाबू जथिन विराटनगर फेर ले आनथिन 1 दर्जन गिलास, बुझे घरक एकटा ग्रह टलि गेलै, फुटऽ दे फुटले। तऽ कहलखिन ई होइते हमर बहिन बेरक मंत्र। कहलखिन लेकिन तेहन हाकिम बुते फुटले जे कोनो ग्रहक चारा नहि चलि रहल छै, सब आबाक छै, चुपचाप छै, के बजतै? किया तऽ साउस is the boss. कहलखिन तऽ बॉस के हाथ से फुटले, ककरो चारा नहि चलै छै एहिठाम। तऽ कहलखिन यदि साउस चाहे जे हमरा घरमे राम राज हुए तऽ बेटी आ पुतोह दुनू को एक दर्जा से देखे। यौ मन लागल छलै अहाँके घटैतियै गुमा पर। लेकिन बूढ़ा एहन छथिन लेकिन बूढ़ी नहि छथिन। ई तऽ एकटा खिस्सा कहलहुँ ताहि दुआरे कहऽ पड़ल। बूढ़ा एहने छथिन लेकिन बूढ़ी एहन नहि। बूढ़ी साउस पुतोहु सबके बराबर बुझऽ चल फुटले फुटले। बोलिए वृंदावन बिहारी लाल की जय। एखन बाजार में अधिकतर एहने चलि रहल छै। हाँ नहीं, बाजार के मतलब संसार रूपी बाजार के। हाँ गोविंद जय जय गोपाल जय जय गोविंद। हे राधा रमण हरि गोविंद जय जय राधा। राधा की जय जय रुक्मणी की जय जय राधा की। हे बांके बिहारी गिरधारी की जय जय बांके। हे बांके बिहारी गिरधारी की जय जय बांके। हे गोविंद जय जय गोपाल जय जय गोविंद। हे राधा रमण हरि गोविंद जय जय राधा। बोलिए आनंद कंद भगवान की। श्री सुखवाच इति दानवदैत्यानां नाविन्दरपतं द्रवं युक्ता करवाणि जतासं वासुदेव पराङ्मुखा। साधित्वामृतं राजस्नापितं सुखानसुरान् वसतां सर्वभूतानां च चौकरणासवदामृतं दृष्ट्वा निरन्तराणां रस्मानां जानि भद्रसामराधदा तदा सर्गणा सर्वे सर्वदानपदवस्तानवसन्तोनं सदेवं नारायणपदाश्रया तत्र देवासुरो नाम्नारुणः परमदारुणानां दशानतीरं चाराजतस्मं चरो हर्षणाः तत्रायोन्यानं समदरसान् सम्प्रतमन् सौरय सप्तास्वारदाधीरं समुद्रमृदङ्गानां भेददामरुणं महान् अतास्वरतवधीनानं जानतानुगतोस्मनं च अर्धवर्धमानं त्रिदिशापदया हयाहीरे सज्जनसङ्गतीनं च चरिष्वानमित्वानं धृतेरणे केचित् गर्ध्वानध्वानदात्पटानं च कृते कङ्कृतवृतेनं च सेनादवासतेऽङ्गले सर्वैर्वैशेरमखड्गैरमुखपुष्पानदारुणेन सुखदार्थैरमुखदानदोषनैर्वैर्गणसानं च सुखैनं च अन्ये सर्वदात्मदोषप्रक्रियेण च शयनजौरभयोरमिराजृतानलोकृतयनं चित्रचप्रदेशानं च सदाश्रेयमहाधनेर्वज्र दन्तेरजनैर्व्याघ्रचामरेण च वासुवासुरदोषिनं च सर्वदानतेन शूद्रां च श्रीरश्मिभिः देवदानववीराणां ध्वजन्यो पाण्डुनन्दनारे चतुर्मालाभिर्यादसादीवसागरौ भैरवचरं बलिसङ्गेरं सहस्रारं च समोपतेरं जायनं विहासमनामानमकामकं मे निर्गतमा सर्वसाङ्गं ग्रामं सङ्गसङ्ग्रामकीकोपेतं च सर्वस्याननं विभो अप्रत्यक्षनामन्तर्देशानां दृश्यमानाभिदर्शनमा तस्त्राजनविद्वानं च सर्वाणिद्रग्रापदेन बालतमानदेशनं च चन्द्रभवतेन सारप्रतेन च जानिविधानं सोऽसुरा नमत्संवरपानानं विप्रचित्तवस्रोपकालं देवधास्रधानं च प्रधेरनाथबलानं सुगैरसंवातोरं च प्रदर्शोविरोचना हयग्रीवः सङ्गशिरा कपिलोर्मेधसनिवेदं च त्रिकाद्रदेनं च शम्भो शम्भसर्वजं भवत्कलाः अरिष्टे अरिष्टनेमि सामसानं च त्रिदादवरं जडस्पादं च निवादकविचादवसानं सोमसुगलं सुन्दरादिवेनं च सर्वे देरम्बगैरं हसुरोद्रदामनानं सुदानसंगासुरदामदानं तिष्ठासुरदानं सुकृतगर्भसमा हीरावतरध्वानं सोऽसुरानं च धासुरदानं नरवरदेरं च स्वानदेवानं च नागादानं व्याजदा लोकपाला सहस्रस्वानं व्याणादेनं दशेनं च जलन्दरहृदेरधीनं च हयन्दरहृदेनं च गजवतमिनयोधनः जयोधवरिन्देनं तारकेनं कृतोसुरं च वरुणोर्मदासं च राजनघटतेतनानं च वस्तुकालनाभेनं सकरमाजमेनं सम्परोर्मिधेष्ठानं च विद्रासो विरोचनः अपराजितेनं नवचेरसेनं च परमान्तरसारेण च पांशिष्यसेन च रोणाद्रदेशां च बोलपांस्तोणिनः निसंभसंभजोर्देवी भद्रकाली तरस्विनीन प्रकाशोदजम्बेन सौचाभ्यहावसोत्कुलं सह वातापि ब्रह्मपुत्रेरनन्दरम कामदेवेन्द्रं एवं राजरथेरं चन्द्रेण चन्देन संकृतेन जमानानां सामदेनं चाचकृष्णदानसेन स्वानतां सर्वदाकृतसर्वनास्परिश्रेण सर्वणविधं च सर्वदुर्गे शाविबन्धे पाले शाविबन्धे सपाले सा श्रीराम शिवकृतेन च जङ्गानं सदानपदादेव स्वानपदानं च पिण्डतां स्वानपदां जनजरदारमणगानं च देशां पदासप्रतीनं च नागधानपरं हरेण तथा कृतवानपदासनं जडस्वानं च विरक्षितानं शिवरां सुकृतपरक्षितेनं च महाभुजे साभरणै सहायुधे शाप्राणस्था भूक्रस्मान देविनं च स्वानविरद्भिनं च वडगान वडामृधे बलेन्द्रे बलवेन्द्रेण तद्वानं दासुरेण तद्विसोतेनं जापाः कृष्मानदक्षं सन्दानं तस्वेगं जरदानं दासवेनं जातगर्भातवचं द्रवसंजगनाथिते ताम जलने होरकाल स्वाननाथभक्तसारमडसमडसात्रक्षानं समागसमधमोरं समावृतमायं जाततः प्रादर्शोलेनं जातराणपरोपरं जाततं स्वाननिर्माणं सर्वाग्नं श्रावस्मरणं च महोरगासुपदेनं सर्वरसकारं स्वानपदं महागजा एवं महामारुडां भूषणं श्रीस्वानं मायासुरदेवं भगवान् ततः सुवर्णासुरदेवेलवेलं सङ्गपाशानकञ्चलोचनः स्वपने तथा हि प्रतिबोधयागते हरिस्मृतिं सर्वविवादमोक्षणमा। दृष्ट्वा दृष्ट्वा पतत गृहीत्वा तेना सदनं चासुभारतदेशं भारतभारतवृद्धेन चक्रेश्वरं विसरणाहत मदमातशिरोधृतिसुरां श्रीमद्भागवते महापुराणे पारमहंसां संहितायाम् अष्टमस्कन्धे नाम दशमोऽध्यायः। श्रीकृष्णार्पणमस्तु। श्रीशोवाच। अथो यदा वज्रं वज्राहायेति चक्रसूरमृतमानसवेदं न वै संसखसिरं च त्वावलां धृतां धृतवतपरमणसतदवसानज्योतपमात्स्वारप्रसमदादिह बलिर्वाच। संग्रामे वर्तमानां च काले न वयं मन्यमानसवानन्दसादरं माकृतवदेनं गृहमन्मतानसुवाच इत्यामिदस्य विभो विरो नराचे विर्मर्दना आकर्णपं विरदात्पराधमरवणाय नरागतोदिरसाम्रासुरं नागसुन्दस्य मनद्रावतकटपदपेनं च प्राहतविरनं दासा तस्मामोहं पापरतस्पदपरपरधें भवनस्मानप्रवासरसकामणिपतिं दृष्टाजम्भोवयसकमसदरमरसानसदेहं सगतिमानसाममादरा शोषन्नवाह शोषन्नवाहं मासादमगतामदगुणानुसारपराजमटप्रजमजमहाबलः कदाप्रमसर्वसंजपसर्वगजानामप्रणामदृष्ट्वापसमं च प्रमं ययो तदारथो मालतेनानदरस्वानदरतेनानदरसृदेहं चरत्मारथं सोलेन जगदातमदोमस्मारयानप्रदेहं चासेजमा सुधर्मसारमालम्ब्य माधुर्यं च इन्द्रजम्बसमृद्धोरं च वज्रेण वाहरशिरः जम्बं सुजातं तस्य ज्ञातुनाथा सर्वसमलपस्वादपरमलदेवसमस्वादपरस्वादपरवादमेघानं हरेरसान्याजोरमरस्वनमधामलश्रीमस्वानं शोकविलाक्षणसानं स्नारणात्रिं भातो अडदमसावकप्रथमसानप्रथमरमणेन सर्वदः सकलेन सकल स्वादाधृता वहरे प्रधान परमधारण स्वानराज गदर्शानराज सुबडमनाज स्वामी सुबडमनाज सदान देवदान सदर्धान महन्तं वज्रं वज्रधरं साधु स्वामी जगादेन सदान प्रदान च जन धर्म तदाहमानवधारण दर्शान जुगान प्रदेशकारण प्रवदमन जासृता सर्वदर्शनाद मनजा प्रागेह कृतेन स्वेन जवसेन च राहिनो देवराजाय धर्म प्रकार पदमावतमग्रते महादेवस्फुतं नातस्य हि तमजपदानुकृतेन चापि किमजपदेव योगेनं भूतमलोकमिमोहनं माजेन रूपसुवृक्षेणं च प्रियापदे कृतवृक्षानं भार्यकृतेन च वृततां भवे तपः सामयं दृष्टां मृत्योजयं विपाटितः अन्ये चापे विलोपेतां सर्वास्त्रतवचाः सोऽयं मृतहुतवज्रो मया जगतमलमगेन नाहतसुवदण्डं ब्रह्मतेजकर्मकारणम् आदेशकर्मस्वानं च वागसारणे दायवसकधवस्वानं च दानमानसमणवृतोरं च मृतुरासुरकृतं च च उपायो भगवनरिपो तामदेवी गिरिमाकरणमकुज्भरमस्मादाध्यायर्थे भवद्भिर्मृतं प्राप्तुं नरनारायणाभजाश्री संयम्यं सुप्रभ्यामानयन्तु मनोरवचापगयमान सर्वे त्रिविष्टपरमदोषानमरेस्विनजानार्दानमदेन च बलं निर्मातायस्तं जागरे उपागमनाद्राक्षानविर्विस्वानविरोधानप्रसानप्रसानसंविनाशविद्याप्रसानं च प्रतिसानस्मृते पार्वजतोरणस्वामप्रतिजगनं श्रीमद्भागवते महापुराणे पारमहंसां संहितायां देवासुरसङ्ग्रामेण एकादशोऽध्यायः। श्रीकृष्णार्पणमस्तु। श्रीपादरायणुवाच। बृहस्पतिर्संवेदं जगद्वेदानपानभरतप्रसानं पुरपादं च प्रस्मारं साधिव्यादृशं। भगवान् तथैव चरणामभोजं श्रेयस्कामानिवासय सदनां सङ्गामं धर्माभ्युदेतं ब्रह्माप्रणपदं शोकमानन्दमात्रं कृतमानन्दपण्डिता विश्वस्य हेवृत्पांश्रमानन्दान्तरेशमृतवेक्षणाग्रेशमेकस्मै सत्यं स्वरूपं या सवर्णं कृताकृतविदेहं वस्तुभेदा अज्ञानस्त्वयि जनेर्विहितो विकल्पो जसमाद् गुणैर्व्यतिक्रमो निरूपाधिकस्य। तम ब्रह्मा किजबन्दतो धर्ममेके एके परम सदसतो परसमपरेशं ये वसन्ति नवशक्तियुतं परं त्वा केचिन्महापुरुष मव्यक्तमाततन्त्रं दाहं परादृदोर्मरिसमोक्षाणमजानन्द्रस्वामृकरसत्तवर्गारमजनमायामचतुर्संसदेत्य भर्त्यादमकपदं सदृवद्मृत्तानं सत्त्वमहितवेक्षेमसदङ्गवासमहितमजगतोर्ध्वानमोक्षोभारतामधिकम् चराचराख्यं सर्वप्रदानवोरुद्वेमदारामया सृष्टारं मानसदेवनेव स्वात्मस्वात्मसपदं मासे सम्मोहितवदित्यावायुतमसपरं सुरा तद्वेक्षं मायातं कर्णकोदरमहिनः श्रीसुकुवाच एव वर्ततो विष्णुर भगवान् शूलबाणना बृहस्भावगम्भीरं गृहसंसर्वभाषदा श्री भगवान् वाच कौतूहलाय दैत्यानां धृतधर्मया कृतानुस्थान सर्वकार्याणि गतिविसर्वादिनेमति प्रसारं दृशं सर्वमानं कामनवर्मन्त्यनं च सङ्कल्पं प्रबोधयाम। श्रीसुकुवाच इति प्रमाण भगवान् सर्वधीरेण प्राकृष्टहारोर्भेदरे परे परे प्रभज्यमानामीव पदच्चलत् पदप्रबालमनयतिं ततस्ततः दक्षं भ्रमन्तकन्तकचाबलैर्व्रजं रोदग्नितारा दोललोचनाम स्वकर्णबिभ्राजतकुण्डलोर्सतं कपोल नीलालकमण्डितानाम् हस्तलतकलमकवरं च वच्चतं सन्नङ्गतनकवामकरेण फल्गुणा निकृतकरणेन कन्दकं विमोहयन्ति जगदात्ममायया। तां भिक्षा गतो विदेरं तानोप्रजस्त्रियावासं ससत्रं लघुमन्त्रोधरत् भवस्य देवस किलानुपश्यतः। एवं तं रुचिरापङ्गिं दर्शनीयं मनोरमां दृष्टं तस्यं मनश्चक्रे सन्त्यामभवः किल तया पत्तत्विगासगतवानविहबला भवान्या पश्यं दानसभारतं मयोषादमागतं विलोकस्था वेदामसं निलमानं वसेवसन्तीर्णावतिष्ठितरक्षाणं भगवान् स्नेहे जन्मकामस्सवसमनीता करणेरोरसयोधवा सोमप्रजातवेगनिर्त्वानश्रमाकेशवपानीयबाहुभ्यं प्रसृजयं सुपगूढा भगवान् हरणाकरणे करुणाकरणी यथा तस्मदमृतप्रसन्ते विक्रस्वान् सरोवरः आत्मानं मोक्षसिद्धिज्ञानं च सर्वसानन्तरादमर्थानयोक्षानं आयादेव विनिर्मिता प्रत्यासो तस्यासो पदमृतो संपादकर्मणमृतकामेन स्वानपदसानभावदस्वानपदे यत्र यत्र दृष्ट्या अहं कलानां रसभौमिव हीनेन सार्वतेन प्रधानन्दानप्रधानप्रयोगात् सहस्रसाहन्तवारपदं वै ससाख्यात वरदा पुराण न तत्र कालो विसतो न वेदास शोकवाच इति ते वेताग्निक्रमं चासारङ्गधन्वना सोऽनन्दविधनेजेन दृष्टः पक्षे महाचलः एतनमहो कृतयन्तो न शृण्वतो नारिष्यते जतु जातोऽसु मद्दाम कचिदः जदुत्तमसलोकगुणानुवर्णनं समस्त संसार परिश्रमापहम् असद्विसङ्घरिं भवागम्यं। प्रपन्नां निवृतवसमानकस्सरमसन्तमत्यं मा कपटजगति वेशो मोह्यं सुरारिम् अस्तमहामुपसृतानां कामपूरं नतोऽस्मि। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टम स्कन्धे नाम द्वादशोऽध्यायः। श्रीकृष्णार्पणमस्तु। राधे। सायंकालीन वेलामे कथाके टाइम किछु आर बढ़बऽ पड़त। 8 से टपत काटा, 8 से बेसी काटा बाजत। इधर भगवान के बाल लीला हेतै, समय छै नहि, समय हेतै तखने कथा हेतै। हाँ, सबे लोक नहि अबै छथिन, हमरा लोक उसने की हेतै। हम एक ओझा जी गेल, ओझा जी गेलै, ओझा जी गेलै मौसमी के पर सुमित की भेल? आदमी ओतेक सबेर एहि गाँवमे लोक साँझे खा कऽ सुति रहै छथिन से एहि गाँवमे नेपालमे कनि लोक सबेरे सुतै छथिन। हँ, बुझै छी। 10 बजे तऽ एक बेर हम कतेक बेर अहाँके फोन कऽ 10 बजे अहाँके टेलीफोन ऑफ कए दियौ, हम सुनि लिअ अहाँके बारेमे। बुझि गेलियै? 10 सबेर सकाल केओ नहि सुतै छै, 9 बजे तक चलू ने अहाँके। 9 बजे 9:30 बजे तक कथा चलैत रहै। कए दिन हम गद्दी पर बैसल रहै छलियै तखन हुनकर फोन अबै छलै, हम किछु नहि केलहुँ, ओकरा ऑन कए देलहुँ, चलू अहाँ सुनि लिअ कनि, किया तऽ कटबै तऽ रिपीट हेतै, एहिसँ बढ़िआँ लिअ। हँ, तकर बाद काटि देलहुँ, बुझि गेलियै बात। गोविंद जय जय गोपाल जय जय गोविंद। हे राधा रमण हरि गोविंद जय जय राधा। हे गोविंद जय जय गोपाल जय जय गोविंद। हे राधा रमण हरि गोविंद जय जय राधा। प्रेम से बोलिए मुरली मनोहर भगवान की जय। श्री सुवाच मनोरमे वसुदं पत्रं श्राद्धेममे हृदयं सपदमवर्धमान स्वागतमे श्रवणस्वागतम श्रियादिरेव जरसान महाभागं सपदवसृजते करसवरदसेनं समवसप्रामृतामृतामृतसमुद्रगा परन्दवादितावसौरद्रां श्रीदेवामृतगणा असनामृतसौराजनदे संजावरन्द्र समदेवसेनं जरस्वामृतगतमृतगतमृतसर्वतवर्ष स्मृता अत्रापि भगवान् भगवद् धर्म कस्य पादितिरेर्भुता आदित्यनामां व्रजो विष्णोर्वामनरूपधृका संक्षेपपूर्वयुक्तानि सप्तमन्त्राणि दारसानादृक्षाणि सर्वदानि च विसर्जनतेजायसकर्मादेशवेदजातप्रकृतिविरेतवनां जातकमलविरेदासां यमो यमो जने श्राद्धदेवा छायाया ससुतां शृणु। शावरणस्पतिकानां भार्या सम्बलसर्वानसेनं जबरदात्मषष्ठमित्र्यार्यानं सावरणसुतामनोहरमलधानं सावरणं तत्र देवासतो। सुरस्त्री गुरुर्वाच जानामि जानामि विद्वान् सद्गारण श्रुतिमृषेरमादिभिन्न ततस्तद्भावेन परस्माश्रितमाकृतं दशविस्तारं स्वारेजः पुनरादिवः भवते समसरसरदेरसरजानाराम भागवते महापुराणे पारमहंसां संहितायाम् अष्टमस्कन्धे पञ्चदशोऽध्यायः। श्रीकृष्णार्पणमस्तु। श्रीशुकवाच एवं पुत्रे सुपरमेश्वरधवाण्डा समर्पितभागवान् समर्पितभागवतं भद्राकृदासनिग्रह लक्षणैरहम अदितिर्वाच भगवान् प्रजादक्ष एवं धर्मान् प्रभाससे तदेव भगवान् तथा कल्याणं धिया कल्याणकृतमा। श्रीशुकवाच कश्यपवाच एतन्मे भगवान् पृष्ठं प्रजा कामसपदमजायताहन्ते प्ररक्षां प्रथमके समृतदोषणमा फाल्गुनश्यामले पक्षे द्वादशाहं वयोवृतः त्रिवृन्दाक्षभक्त्या परमयान्वितः श्रीनिवासं चतुर्दशां च मन्त्रमदीरयेत् त्वमदेव्यातवराहे नमस्तुभ्यं भगवते पुरुषाय महेशे सर्वभूतादिविनाशाय वासुदेवाय साक्षिणे नवोक्ताय सुखमाय प्रधानपुरुषाय च चतुर्विंशतिमाय गुणसंज्ञान हेतवे नमो समनेर्पदे सदाय धन्दवे सप्रहस्ताय ज्ञाय मन्त्रे विद्यात्मने नमः। नमः नमः शिवाय नमः शिवाय रुद्राय नमः शक्तिधराय च सर्वविद्याधिपते नमः च भूतानां नमः। नमो हिरण्यगर्भाय प्राणाय जगदात्मे योगेश्वराय सूर्याय नमस्ते योगहेतवे नमस्ते आदिदेवाय साक्षिभूताय ते नमः। नारायणाय ऋषे नाराय हरये नाराय हरये नमः। नमो मरकत श्यामपवसे दिगम्बद्गतश्रीरमकेशवाय नमस्तुभ्यं नमस्ते वेदवाससे श्रेयसोधीना आदरेणोमवास। वासुदेवत्वं देवाश्रेष्ठपादपद्मयो सुबन्धं ममापेदं भगवान् मे प्रसीदताम्। एतैरवन्ते हृकीकेशरामयास्कृतं स्वानं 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 ब्रह्मचार्य तद्गायं एवं ततः विविध मेदगोपजेन पूजामहतं क्रियात् श्रमाण पचदं गृहदानं साम्य समेतं च सुदेन्द्र समेतं सुसमादान निवेदनं च प्रदुग्धात् आचार्यं गान संपरम सदान हृदय रुद्र सानद्र सानाध्रमणेन जयदं दान हृदय संसदे अन्यास ब्राह्मणा सत्कानं चेतं च तत्र समागता दक्षिणामकरे दत्यात्र समर सामः अयं मे सर्वाख्यानं सर्वप्रतिप्रसपरमतपसारपदं मतेदां कृते श्रमणदेहं साक्षात् तस्मादे श्रीमद्भागवते महापुराणे पारमहंसां संहितायाम् अष्टमस्कन्धे द्वितीयोऽर्थकथनां षोडशोऽध्यायः। श्रीकृष्णार्पणमस्तु। श्रीशुकवाच स्वेयं गृहेद परसक्तगणाय भुवने स्वस्थाय सस्त्रिभगवान् व्यापादतास्ततमसे हरे नमस्ते। आयुः परमपपुरभिष्टतल्यमलक्षमश्रीदौरभरसासकलयोगगुणात्रिवरगा ज्ञानं च केवलमनन्तभवन्ति तिष्ठातस्तो नृणामकमो सपत्नं जयदाधिराशि। श्रीशुकवाच आदित्येवं स्तवोराज भगवान् प्रसीदभूतानां समर्पवाच महारस भगवान् वाच देवमाधवात्यान्विज्ञानतया श्रीणां श्यावितानां स्वधातः धर्मतेन समर्पधारणा स्वामलधारासनं च प्रभुश्रद्धया सेवितमा। इंद्र ज्येष्ठे नमो ब्रह्मणदेवाय नमो ब्रह्मणदेवाय त्रिगुणाय नमो नमः। नमस्ते प्रसन्नगर्भाय वेदगर्भाय वेदसे त्रिनाभाय त्रिविष्टाय सविष्टाय विष्णवे। त्वमारेन्द्र भुवनसमध्यं सत्यवस्मजमाहुर्जपनां प्रजापतीनां सर्वविष्णु दिवौकसामदे दिवच्युतानां। पारायणं गौरीव मज्जतोपसो। श्रीमद्भागवते महापुराणे पारमहंसां संहिताम् अष्टमस्कन्धे वामनप्रादुर्भावेन सप्तदशोऽध्यायः। श्रीकृष्णार्पणमस्तु। श्रीशोकवाच इत्थं प्रस्वानरं दिशा प्रसेदस्तां च सर्वे चित्रवादित्रतुर्यां च निर्घोषतमलो भवता प्रीता बृहस्पतिर् ब्रह्मसूत्रं मेघवं सपोददा ततो कृष्णाधरं भगवतं सुवर्णस्पतिं स्वागतेनाभिवन्द्यातपादो भगवतो बलि स्वागतं ते नमस्तुभ्यं ब्रह्मणं कृपां दिवस्मरं भगवान् ध्रुवं च यद यद परवंश लक्ष्मीन श्रीमद्भागवते महापुराणे पारमहंसां संहितायाम् अष्टम स्कन्धे नाम अष्टादशोऽध्यायः। श्रीकृष्णार्पणमस्तु। राधे राधे। सुतै छथिन से अहाँ सब कोना बुझै छियै? नहि बुझै छियै, हम सुति रहलियै। हमरा नीक लागै छै, हम द्वारका जी से देखै छी। के लिए अहाँ जाके 5 करीब सबेर सकाल हम ज्ञान है चरण बता धर्म के बात राधे राधे। घर शाम के बाद राधे राधे। जखन गाड़ी चलै छै। जे एगो सुति रहल तऽ पसीना लटपटाए लागल छै, ओकरा ओकरा बच्चा करै छै, हे जगह हे जगह। तऽ कोनो अहाँके नहि ईमानदारी बतल सफरमे ड्राइवर तऽ नहि सुतबाक चाही। ओ अगर झाँक मारत पश्चिम जायत, ओकरा अहाँके हे खबरदार जाउ, आइ गाड़ी रोकू, उठो, सीधा चलो। अहाँ झुकबै, गुरुजी झुकता भए गेल। जय श्री नारायण। ओ हा हा करै छथिन, अथी करै छथिन अहाँके कारण छै। जतने ड्राइवर कोनो कोनो गाड़ीमे की नहि, कोनो कोनो देखै छियै अहाँके आगूमे गाड़ीमे बैसल ड्राइवर सब। यौ, जकरा अहाँ झुकब कहै छियै, हम कहै छियै ओ ध्यान करै छै। हम ओहि बातके मानै नहि छी। ओ ध्यान करै छै। द्वारकाधीशके नाममे तऽ बड्ड हल्ला होइ छै। द्वारकाधीशके नावमे जाइमे गेलियै द्वारकाधीश, बहुत हल्ला होइ छै नावमे। जय हो द्वारकाधीश। एकटा कहै छै सब नहि, हँ, जय हो जय हो। ओ ने ड्राइवरमे बहुत आदमी सुति रहै छै आगूके सीटपर। ओ ड्राइवर चलाबै छै आ कहि बहुत कारबार जाइ छै। आब छै। राधे राधे, राधे राधे। टिकल छी अहाँके, टिकल छी अहाँ। जे अहाँ चलाउ ने गड़गड़ा कऽ, जे अहाँ चलाउ। सबसँ छबे फाड़ा लागै छै बेसी काल। अहाँके धन्यवाद अछि जे ओते काल बैस कऽ आ तहन इहो चलैत रहै छै। जे हाथ पैर नहि रहै छै ने, भगवाने भए जेतै। हँ, भगवान हाथ पैर दए देलकै। बैसै छियै, एक हाथसँ दाबैत रहै छियै छाबा कए, तहन बैसब। ए सुनू ने, हैया 29 घंटाके एहिठमाके एहिठमा समापन हेतै, 30 घंटाके फेर बढ़ि जेतै। आ 3 महीनासँ हम इएह देखै छी, बैठो उतरू, बैठो उतरू। भगवान प्रभुजी हाथ पैर दए देलकै कनि, ताहि दुआरे साक्षात भगवाने भए गेलै। 7 दिनमे तऽ हमरा कहलहुँ ने, हमरा मने हम कोनो अथी नहि कहलहुँ, मजाक नहि केलहुँ अहाँसँ। ई तऽ 7 दिन लए के मारि करे 7 रातिओ तक नहि ई झुकता। एहि दुआरे जे भरि दिन तऽ ई घुमिते रहै छथिन, कनिया एहिटा समयमे ई बैसल छथि। हँ, तऽ ताहि दुआरे ई नहि झुकता। एना छै, हम अहाँके आ हमरा सब 12 महीना जाबे एक नींद सुतबै नहि, ताबे कल्याणे नहि। चिन्ता की छै ने कि पार्वती महादेव नहि छै आ पार्वती पड़ि रहल पैर लग, एको बेर देख कऽ खसल तऽ सब थैर दूर भए गेल। इएह छथिन पार्वती। ए एखन नहि किछु कहब। एखन चुपचाप बहु रहू। एखन नहि किछु कहियौ। एखन राधे राधे। बिरनी खोतामे के हाथ नहि दियौ। जय राधे राधे। सब बतलाबू करता तकर बाद। कहानी बताबू एके समय नींदो टूट नींदो अहाँके मामी मामी अब्बा अब्बा कतऽ गेलियै अपना सब? तिरुपति बालाजी, तिरुपति बालाजी गेलहुँ, बुझलियै? लाइन एतऽसँ लऽ कऽ अहाँ गाम पर आ सुनू ने, बदललै ने बहुत। तऽ हम की केलहुँ तऽ एकटा स्पीड ओहिठमा जा कऽ बैसि रहलहुँ। ओकरा जबरदस्ती अहाँके ओ हमरासँ हाथ कए जबरदस्ती ओकर हाथ पकड़ि कऽ तानि लेलहुँ, हाथ मिलेलहुँ जबरदस्ती। अहाँ बैसल छी, ओकर हाथे पकड़ि कऽ तानि लेलहुँ। रोमांटिक छै अहाँके, भगवानके कहानी ओ छै। तकर बाद ओतऽसँ गेलियै, बुझलियै? बुझलियै पंडीजी, एकर बाद की भेलै? गिरजा नहि दै छियै। भगवान अहाँ छी आ हम एहिठाम गेट छी, एहिमे साक्षात ब्रह्मा छी। अहाँ छाती हम आपको मलकाइ नहि कहै छी, अहाँ मलकाइ कहै छी, मलकाइ नहि भए गेल। ओ कल लग रहै आ मामी मामा हमर ओहि कलसँ आगू आ एकटा आरो आदमी शिवेन झाके बेटा रहै, ओ आगू। कहलियै मलकाइन दौड़ कऽ 10 मिनट लागि से दौड़ैमे एलै आ ओ चौसिंगी कऽ चलि गेलै। उम्हरसँ ओ शिवेन झाके बेटा कहै छै ओकरा रोकलकै, रुको आपा आपा, बुझलियै? उसको मद्रासी भाषा ज्ञान आपा आपा कहिए तब जाने के लिए पापा है। मम्मा मामी हमर दौड़ के इहो आयल। अब हम के हमारा आपा आपा पीछे जाने दो। शिवेन झा के दू आदमी तबे देलकै, बाबा आदमी उठि गेलै। आ हमसब सामनेमे, हमसब तकरा मन्दिरमे केओ नहि, हम पाँचे आदमी। हर तीर्थ मे कए देने छै। हमरा नहि कोनो, हमरा नहि कोनो। जिलेबिया मोड़ हरेक तीर्थमे कए देने छै, हर तीर्थ जतऽ जाउ ततऽ ई जिलेबिया मोड़ घुमै। प्रेम से बोल दे वृंदावन बिहारी लाल की। रसोवाच इति वैरोत्रधानसरसतैर्सम्मा भगवान् प्रतिस्वान् श्री भगवान् वाचा पचस्तेन सुवर्तम् आकलोचन्दरयुक्तं यशस्करमा यस्य प्रमाणं मृगं सम्पराय देवतां कलवर्धं प्रशान्तं प्रतिस्वान् देनं च कृपणः माना प्रख्यातस्वयं यथार्थजातीरमतर्थे न सन्ति तीर्थे युधे जागरणार्धनं ब्रह्मघातपरमशूद्रपाचुस्मतकलेशमानमलेन जातो जतो जातो शरण्याक्षरेकम् इमां महिमा पृथिवीं पृथगेव नाविन्दात्मगदायुधारस्वानदृशमुद्धारमागतमनात्मानुजयं मेने तद्वीर्यं च भयस्मरः दशमवादपदं भ्राता हिरण्यकस्फुरप्रवरं हन्तुं राधरं कृतो जगाम निर्यमहय तमायन्तमस्मालोक्य शूलपाणं कृतान्तपदचन्द्यामास कालाग्यो विष्णुमायाविनम्रजतप्रधानप्रधानविदयस्वानपदजयस्मारदाशिवस्मारनभोसेर्मालामाधावतो विसन्दान सुरेन्द्र स्वर्णानि देह सतधारेन्द्रेण सुरगण चित्तानंद निकेतम परमेश्वरनेन स्वात्मगतो नाद क्षमावदामदाकप्रमाणमत्कानं विष्णुमदविशारं च ततरसवीरः आपस्समने देहोवाचं मान विष्णुतं जगतः भातृहामे गतौ नूनं यतो नावर्तते पुमां वैरानुबन्धं एतावानुते सञ्चादेहिनाम् अज्ञानप्रभवो मन्योरलङ्घनोवन्नदानं पिताश्रुतपतेरं च स्वानवत्सलानं सोमागर्भानद्रदेहं च याचितः भवानायाश्रुतवन्तसानं च गृहिणीति ब्राह्मणे प्रवृत्तधानपरात्मेन समात्मप्रतिमिटसङ्ग्रहेण च पदरसवार्पदां वृन्देत्रिन्दास्मदानपदामम नान्यतमे कामये राजवद्यानं जगदीश्वरातेन प्राप्नोति विद्वानं श्रोधानं च प्रतिग्रह। बलिर्वाच अहो ब्राह्मणदायादा वाचास्ते वृतसम्मता तम बालो बाली सुमति स्वार्थं प्रत्यवधो यथा मावचो भेषमाराधं लोकानाथमीश्वरम पदत्रयं वृणे तेजोपद्वीमां दीपदासु समा नापमानभवार्थभ्यसुरतप्रदानघटतेन स्वादृतिकरं भूमि परोपामकर्मदिग् श्री भगवान् वाचा यदन्तवसूर्यप्रतिष्ठां त्रैलोक्यामृतेन्द्रियाण सुगन्धि सर्वे वृत्तानं प्रदानं जानपसर्ववेदेयं च सपदीपवेक्ष्यां सपदीपादपतोरं जेषावेदं नाथानाथगानाथं कृष्णानं सदमा यदक्षरपवनेन सन्तोषवर्धे सुखमा सोयमा पुनसोयं हृदे सानर्थकामयदक्षोपवनेन संस्तवनप्रदोयनं सर्वानादेव स्वयं हृदयं दातृप्रदासुधानदेशमजातस्मात्रप्रधानेन प्रणे त्वद भरतरसभातमेतावदेवसन्दोहं मितं यावत् प्रयोजनम श्रीशोकवाच यतः शिष्यं राहृदं एष वैरोचनः साक्षात् भगवान् विष्णुरव्ययः कश्यपादरजाता देवानमकारसाधकर्तृतविश्वानं तेजोजसहस्रतमात्रधानसक्रायं मायामानवको हरिरं त्रिविक्रमलोकान् विश्वकानकरसत्यं सर्वसंशमेतत्वामूढप्रतिषदेकमामकदमा क्रमतो गामपदेकेन तदेन च दिवं विभोर्विमामेहतान् प्रतिरसानकदोदेन दृष्टानेन प्रसादं सुप्रदेशं प्रसादं जोनेशं कृतमाद्यान्तरूपान् नादत्तानं। सर्वसंततेनं च मृत्युर्विपद्यते। दानं यज्ञस्तपः कर्म लोके वृत्तिमतो यथा धर्माय हृदयर्थाय कामाय स्वजनाय च यज्ञदा पञ्चदा विदृदानं च विभामत्रं च मोदते। अत्रापि भरदेवं च शृण्वसपटतमानं शतमटदाधं चक्रवर्तिं श्रद्धानां ततं सत्यं वसुफलं ज्ञानधरतं गीयते। वृक्षे दुष्कृते स्त्रीसु नरन विवाहे च स्त्रीसु नरन विवाहे च वृत्त्यर्थे प्राण संकटे को ब्राह्मणार्थे हिंसायां नानृतं स्याज्जुगपसितमा। श्रीमद्भागवते महापुराणे पारमहंसां संहितायां वामन प्रादुर्भावे ऊनविंशोऽध्यायः। श्रीकृष्णार्पणमस्तु। श्रीशुकुवाच बलि बलिरेवं जद जदवासते लोकसुदेनं जदनादिकं मातसत्यागरपतं किं स्वानादेन च दिनप्रपन्ते भूतानां सारसपिटदेन जद्विभानप्रतेन च प्रकलसोदरास जेरेयं भवजेन प्राणस्वाननुर्देनं च देशमकालसलोकानमनासोदेकतं भवेनं सर्वानं देवी ब्रह्मसेन मृतानदातया न तथा कृतायातो श्रद्धामे च धनतेजमनसं च करुणाक्षरं सोपनं च तर्थे कामोपनयनं च प्रगते कृतः स्वामिप्रधां च भासं ततो मटवरस्य हरधामिवांसितं मा च जन्दे जगदां च भगवन्तां प्रसवां च प्रधानकोविदां स एव विष्णुर्वरदोस्तो वापरो दास्याममस्ये जगमिप्सितां मुने जतपसावधर्मेण तीर्थं दण्डितमानज्ञः तीर्थं पण्डितमानज्ञानस्तपितं दीक्षां सर्वसां कर्तैर्स्वानां एवं सप्तः सवर्णामनस्थानं ततो महानवामहाय ददामि यत्सुपदमार्गमाविद्या विद्याबलागत्यापकनिजालकमावलीमानन्द्यं सकलसंजाहेमा मजनो यजपदां यजमानः स्वयं तस्य श्रीमद्वादियुगं वदा अवजनेमाजपतेनं च तपस्भावेन सदासुन्दरदेवदेवतागणागन्धर्वविद्याधरसत्रचारणात् सर्वे विगृह्णन्ति व्यार्जमं च प्रसवनप्रसवदानवेदा नेतुरतन्दोभयः सहस्रसौरं गन्धर्वसिद्धाकण्ठसाधक मनुष्यमानेन कथं तस्करमद्वानदां तदवामनं रसवानं हरिणं तस्य मृतमात्मकं माघो विद्याधरोऽसि सततं प्रयत्नस्तनो मा क्षमाशयकोच सुनन्दमक्षास्तरे द्वितीयं प्रथमादृतिष्ठं नवे तृतीयां तृतीयमखिलां सौरग्रं सौरप्रदोधेन तपसा परमगतः श्रीमद्भागवते महापुराणे पारमहंसां संहितायाम् अष्टमस्कन्धेनां विंशतितमोऽध्यायः। श्रीकृष्णार्पणमस्तु। श्रीशोकवाच सत्यं सदक्षान् ब्रह्मगन्धविनस्वाणाथपटपटगातामृतविश्राद्धमृतां च सनन्दनाद्यानवदेव योगनं वेदोपवेदानि मानवतां च मातृपतिर्निधानसंज्ञा ये च परियोगतमासृतवेदा ज्ञानागिनारन्धितकर्मकर्मसारं सर्वमन्दिरे श्रद्धान् वार्ता ब्रह्मादय लोकनाथ सनाथाय समाधना शत्रुणा सर्वस्वनवर्तन स्वानवर्तन सतपद स्वागतम स्वागतम भाससक्यम जपनम सदापदम स्वागतम भरतोसरम त्यात्रम सर्वतमम हंतम स्वागतम भासनम रचितो बड़े राजन ध्वनिदान दान रहस्यानम जना विष्णु प्रदेश संविधान विधानम च नंद सुनंदो जना नंदः सुनंदो धजयो विजय प्रणवो बलः मदम गदा समुद्रजयं च प्रद्रा जयन्तम हृदय सर्वसंतोषात्मकं सर्वस्वागतं सुखां दृष्ट्वा पुरुषानुचरैर्बलि वार्यामसकृतप्रसारणात्मसं हे विप्रचते हे राहो हे रे मे हे विप्रचेते हे राहो हे विप्रचेते हे राहो हे मे मे श्रेयसं गजानामध्यतनिर्वत्तं न कालो समर्थकर्मकृता यः प्रवसर्भूतां सुखदुःखमहोत्वीनं नावदन्ते ज्ञानं प्रसरसर्ववानं हाहाकारो महानाशे दुर्वदस सर्वदोषं नष्टस्त्रियं सर्वं प्राप्ताग्रसमर्वापदां द्रवते परसमनदास्वादाभिं हें सर्वा तीर्थेमपकल्पस्वरं दातपटपटे जातावत् ब्रह्मजमदेग्रमगमाय क्रान्तो परलोकं जगज्जं स्वरलोकस्तोतति त्वयाहं कदाचित् समा श्रीमद्भागवते महापुराणे पारमहंसां संहितायाम् अष्टमस्कन्धेनां एकविंशोऽध्यायः। श्रीकृष्णार्पणमस्तु। श्रीशुकुवाच एवं विप्रकृतो माता पिता भ्राता सुहृदस्यापि सन्ति त्वमनूनं सुराणामनापारोक्षं परमो गुरो जो भवदीय सम्मतं साधुवादः भवदविवेक्षेण तुरतपरिवेशं च मर्तस्य गेहे कृतवासरोवरमजपस्वामरात्पदमम द्रवं प्रपदे इत्येवं तस्येदं भास्मान् सुपटलात् भगवते। Sri तेषां सकृतमपि भो श्रीमद्भागवते महापुराणे पारमहंसां संहितायाम् अष्टम स्कन्धेनां त्रयोविंशोऽध्यायः श्रीकृष्णार्पणमस्तु। राजोवाच भगवत स्रोतमिच्छामि हरितक्रमणवतारकथामाश्रुतविश्रमा जतर्थमतमरूपं माधुमलोकजपदमातमहृदरसमकरगसमे विश्रमायतन्न भगवान् सर्वधारभक्तवर्षैर्वतमृतृतमसर्वकामं सद्वाच यद्यक्तं शरणादिन भगवान् वादरायण वाचरतं शरणवत्स्वरूपेण तत्सुवाच गोपिप्र साधूनां छन्दसां चेश्वरः हे रक्षादर्शनतं धीरं च धर्मस्याभसेवहि। नारायण परोप्यां तपः सलिलासनः सत्यप्रदो सत्यप्रदो निरगतां सहायो तोयेन भारत उत्तरजनदितो यस्मरं भगवान साक्षात् हरिनारायणोपयोरमनुग्रहाय भूतानन्दस्वरूपं जगद्रोगसां नमस्ते पुरुषश्रेष्ठवानरेश्वरं च भक्तानन्दरधीरं च भक्तोरमरात्मरभ्रं सर्वे लोका सर्वे लीलावतारास्ते भूतानुभूतेर्वयादृशानुरूपं कृतप्रपदाकृतमादनोते साकात्मता संजमनवसुतभगतमृता ब्रह्म सनातनमा आदिर्वृता सत्यव्रतस्य राजर्षे मायामत्यज सारङ्गिना संवादमता श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टम स्कन्धे चतुर्विंशोऽध्यायः। हरिः ओं तत्सतः। सस्ता नहीं पड़ै छै। भगवाने देने रहितै, देने रहिता, अपने देने रहिता, खिचड़ी मुँहे का देने रहिता। मेहनत करी। समय नहीं भेल। द्वारकाधीश महाराज की जय। कहाँ प्रवक्ता सब रहै छै बारे करे जेबो नहि करै छै जौन नहि ने आयल जो करे। स्थलों पर बाहर बैठल फट जाके फट फट एहन आदमीके हमरा हमरा अथी छै अहाँके हमरा सत्संग बहुत मतलब खरबपति भागी ओकर जे धिया पुता सब छै 5 6 टा बुझलियै। वो करोड़ रुपया करो तो ओकर 4 5 टा से धिया बंसर आगे लागै छै। एकोटा सीधा नहि छै। पंडित सब कहै छै पंडित मान नहि करा प्रभु पंडित रहै तहिना वक्ता रहै। पंडित साफ निछछ भए गेल पंडित ओकरा आरती बाबू। अहाँ तऽ कहै छै भैंस गाय 3 बजे आबऽ 3 स्कूलके मुँह नहि देखलियै अहाँके बुझि गेलहुँ। हमरा एहिठमा तऽ नहि छै, हमरा बाहर बाहरसँ हमरा बाहरके जतेक आदमी सब कॉन्टैक्ट छै गाममे नहि छै। अहाँके गाममे तीर्थू भरतू रहतू कहै छी हम पकड़ि चलैत रहैया। राधे राधे। जवाब। बल हुए आ जतेक ज्ञान हुए ताहिमे कतहु कतहु चीज नहि करियौ। करी तऽ नीक जगह नहि केने साफे छोड़ि। कतऽ भागलै? दोसर बात आरो एकटा छै अहाँके, अहाँ मेहनत करै छी, हमरा आदमीके सोचबाक चाही, करबाक चाही। गायके दुहै छै, कनियो आबैत हम तऽ साफ नहि करब। हमरा तऽ छुट्टिए नहि यऽ, ताहि दुआरे, नहि तऽ बिना नगदे तऽ हुनका एहिठाम 2-4-5 दिन रहितहुँ, तखन हमरा हिनकर प्रवचन नीकसँ सुझाय। सब प्रभुके दया छै जे नहि करै छै। हुनका तऽ की छै? भाइ साहब आराम करै छै, बुझलियै सरकार? हमर भाइ साहब आराम करै छै डेली 12 से 1। आदमी एक बेर गेलै कहीं कात, एक बेर गेलै कहीं कात से हुनकर सब चीज ठीक भए गेल। हमरा अहाँके अगर पड़ि गेलै सार चकना चूर भए जायत। सर्कसमे कोनो हाथीके नहि देखै छियै? हाथी चढ़ै छै पाथीपर, ओकरा फाँकि लऽ कऽ टाँगा देलक, टाँगा देलक। दोसर हाथी रहतै तऽ ओ तऽ जय श्री राम ने कए देतै। सबके नकली छै, असली दिया नहि मिललै अहाँके घर साफ करैवला। मारलौ अहाँके, ककरा कहबै? मारबे करतै। माइक हमर साँसके पकड़ऽ लागल तहन बुझलहुँ जे माइक ठीक छै। गोली पकड़ल तहन बुझलहुँ। राजोवाच मन्वन्तराणि सर्वाणि तीर्थानि श्रोतानि मे विरयानन्तविरयसंहरे सत्रकृतानि च जोषो सत्प्रतव नाम राजर्षिर्भिरेश्वरमगानं ज्योतिर्कल्पन्ते देवसेवया च देवी विश्वतः पुत्रो वनरारी श्रुतं मातृतस्तं जदक्तारं च यत्थिवाको ब्रह्मकार्पारं तेषां सम्प्रदक ब्राह्मण वंशानुजगतानि चारमकृतवत्सं महाभागानित्यं सहस्रोतां भिरानं जेते चे ये भूता ये भवितस्सानं भवन्तस्सादिनाशे तेषां निवर्तेराण सर्वेषां पदविक्रमात् सुतवाच। एवं परीक्षिताराज्ञा सदृशे वरुणविद्यमादीनां पृष्ठे प्रोवाच भगवान् सुखं च परं धर्मपिता श्रीशोकवाचानं श्रुतमानभवनसम्राचर्येण परं देवानशक्तेन निस्तरतोरं भक्तं च परससधीरपे परापरेषां भूतानामात्मानं सपरसपरासुतारविस्वाराकल्पं तीर्मगजनं महाराजाय समर्थानं चतुरानना बलीचपरजासानं च जज्ञेतस्थापयस्वारं दक्षायण श्रुतोदित्यान् विश्वावान् भवत्सुतानं ततो मनस्रादेवेन संज्ञायामास भारत श्रद्धाय वचनयामास सन्तसपुत्रान् समयात्मजनक्ष्वारवान् च दशमर्गवचारपञ्चगोविन्दवनं च प्रजासमनाप्रभम् वसिष्ठ भगवान किरणत्रार्जुनदेन प्रजाधर्मघोरं श्रद्धापतिपतिभिन्नसंजातस्वारप्रजापतिपरप्रदान तेन मरकारकाराणां च मृळकिरणन्दजगधानकृतेन गणेकाराणां सामवादनतामिलोकानप्रार्थानं भगवान् यत्प्रथम जातकर्मत्रपरमवादनसमनवैशम्पानेवं मेवं साधनमकरणद्रव्यवक्तारमजगद्रवसारां च उदवतिस्वारं च भगवतोदयानं च स्मरणवदस्सा भगवान् प्रपितामहरस्वारं ज्ञातावभासेरभिनन्दनमा। एतत् संकल्पवेशानवक्ति सुविधातान तथापरतेन सुपदानिनां ते सर्वविराज भगवान् स महासर्वपारपंचकाम्यानं तस्यैकाम्बरं तश्च भगवान् ईश्वर ददा विलाभवतेन सततं सर्वपारदां महासर्वमणमेयमणेन सर्वदानं सर्वदानं सुदर्शनं साकमारमगदस्तानं चावराविवेशायत्रास भगवान् सम्मान सोमयान स्मरण प्रेषकवासोदमन परिविधान सत्प्रास्मरण सततं सपरमं निर्वा तथा तदगणा सर्वे रङ्गान् विपर्यन्त सामन सर्वस्वान भिक्षमानं तपसराज वाच दिव्यतमकरं भगवान् कृता। श्रीसुखवाच एकदा श्रीकृष्णार्पणमस्तु। श्रीशुकवाच एवं एकां जगरावलवानं च आशीर्वाख्याभ्यञ्जानं नातिप्रतिमानं हनुमत्सुदानं मदलं वेदानं लोकनस्मृतमनेन यततं जराग्रस्तमत्यसम्मतं विहाय जारं भजते सुमध्यगं कथं कथं मदस्तेन नगन्यथा सदां कस्प्रसोदो कलदोसनमदं व्यवसजानं यदत्र मदस्मर्तसरसमागदानवम् एवं प्रधानं विभद्रमसमानानं सुतस्मितावाच तात्र जमाता तथैव भृगुनन्दनः शासं सवित्तेदव सर्वप्रसवानवावलम्बनं विस्मतं परं प्रीतसतनयानं रस्वजेनं सोमेन याजनं वीरं ग्रहं सोमस्नाग्रहे आसोमप्रसवामहेन्द्रं स्वेनते साहन्तमतमादेवतैर्यस्तेनां समाग्रतयं च अनमजानस्ता सर्वे ग्रहं सोमसदासनो घृतमानमिन्द्रबलमजाहतां रसगतो नतानर्सोर्भवडसेनमद्रत्यानमसर्यातिर्भवनं पुत्रानर्तानमिदेवतो भवत् सोवन्दं समुद्रेण गणिमित्रमानुसस्तिमस्वेन सोमादाय विभङ्गदं स्वार्थं समानादन्तात्मानसारं भगवान् ब्रह्मा रहस्यतमवाचः। अहो अहो राजनिर्दस्थाते कालिन्दे कृतानं च तत्पत्रादृतानं गोत्राणं च निर्स्वानां कन्यारत्नराजरत्नाय देहि भो भो भारत भगवान् भूतभावना अविरतो निजांसेन त्यक्तं पुरिरास्तां सुतं जाक्ष्मान्बलाय बलशालिने वरदाक्षां गतो राजा तत्त्वं नारायणाश्रयम्। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे नाम तृतीयोऽध्यायः। श्रीकृष्णार्पणमस्तु। कथी कोकिया चाहो तू कोकिया के सही कोकिया छी। जड़े में बीमारी छौ ठीक हो जेतौ तखन इलाज होइ छै। ध्यान हमर आबै छै की कोकिया छै अहाँके तऽ ध्यान नहि देतै अहाँके। जड़े में बीमारी छै ठीक हो जेतौ तखन इलाज होइ छै। आवाज बाहर बुझाइ छै। ई हमरे में छै अहाँके, ई हमरे में छै, ई हमरे में छै। आवाज और हमरे सब है पंखा बजै छै। पंखा बाजै छै। तखन ने पकड़बै पंखा के आवाज हमरा पकड़बै। सामने भी है आवाज उम्हर से अबै छै। अपन आबै छै। आबै छै आब पकड़ा गेलै। कहलियै हमरे मे कहलियै हमरा मे नहि छै, हमर तऽ खुलल छै एकदम पूरा। पाइप सब नहि कहलियै अहाँके सफा कए देलक बिनामे सफा। हाँ वएह देखलियौ, देखलियै वएह। हाँ पंखा नहि गेलै तखन बन्द नहि गेलै, आ पंखा एको बेर बन्द नहि हेतै। चला ना बहुत चला, लेकिन एकरा कनि टाइम छै सगरे हेतै। मामूवला के मामाके परेशान छै। हेलो अच्छा भऽ गेलै, आब हमरा काज सम्पन्न करऽ जायब तहन एकरा। हाँ बंद करो। हाँ हाँ पकड़ता तो छोड़ता नहीं, छोड़ता तो पकड़ता। जय राधे राधे परमेश्वर भगवान। हमरा कहिए कि भोर साँझ राखब हुनकर चरणामृत ली, भोर साँझ हुनकर चरणामृत ली। श्री कृष्ण। राधे राधे। बुझल बुझि गेलियै ठीक लागलै। हाँ हैया हैया पकड़ि लेलकै, पकड़ै वला पकड़ि लेलकै, सही पकड़ा। अथी सही पकड़ा। खाली बचिए यो गंजी सॉरी गंजी पंडित जी सब एक बेर मास्टर पढ़ा देलक, आब 100 दिन पढ़ाबैके जरूरी छै, तऽ घुसखोर मास्टर विद्यार्थी छी।